नमः श्री यतिराजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने वेदानाम् अपौरुषेयत्व विषये ह्यः अस्माभिः अन्ते विचार्यमाणमासीत्। तत्र अन्ततः मया इदम् उक्तम्, एकः अनुमानप्रयोगः उक्तः। वेदः अपौरुषेयः अस्मर्यमाणकर्तृकत्व अवश्यस्मर्तव्यत्वे सति अस्मर्यमाणकर्तृकत्वात् इति। अवश्यस्मर्तव्यत्वे सति अस्मर्यमाणकर्तृकत्वम् इति तत्र हेतुः। अस्मर्यमाणकर्तृकत्वं नाम किम्? अस्मर्यमाणः कर्ता यस्य सः अस्मर्यमाणकर्तृकः, तस्य भावः अस्मर्यमाणकर्तृकत्वम्। तदानीं शङ्का भवति, कर्ता न स्मर्यते इत्येतावन्मात्रेण तस्य कर्ता नास्ति इति निश्चेतुं शक्यते वा इति? अवश्यं न शक्यते। अत एव दलान्तरं हेतौ वर्तते। केवलम् अस्मर्यमाणकर्तृकत्वमात्रं हेतुर्न, किन्तु अवश्यस्मर्तव्यत्वे सति अस्मर्यमाणकर्तृकत्वम् इति। अवश्यं स्मर्तव्यः यः कर्ता सः न स्मर्यते। ईदृशी स्थितिः वेदस्य विषये अस्ति। यद्यपि वेदसम्बन्धित्वेन अनेके पुरुषाः स्मर्यन्ते, ऋषिवर्याः, ऋषयः स्मर्यन्ते। कदाचित् साक्षात् परमेश्वरः स्मर्यते। परन्तु एते सर्वेपि नूतनतया वेदं रचितवन्तः इति तु कुत्रापि व्यवहारो नास्ति। शिष्टानां मध्येपि व्यवहारो नास्ति। कुत्रापि ग्रन्थेष्वपि तथा निर्देशो न लभ्यते। प्राचीनतमं ग्रन्थं पश्यन्तु भवन्तः, कुत्रापि एतेषु मध्ये केनचित् सः विरचितः, तेन विरचितमिदं वाक्यम् इति तु व्यवहारो नैव द्रष्टुं शक्यते। ईश्वरः यदा वेदसम्बन्धित्वेन वेदकर्ता इत्युच्यते तदानीमपि सः न करोति, किन्तु वेदस्य प्रकाशकः। गतकल्पीयं वेदं तथैव अनुस्मृत्य ऋषीन् उद्बोधयति इत्यादिकं द्रष्टुं शक्यते पुराणादि सम्प्रदायानुसारेण। कुत्रापि नूतनतया वेदं रचयति इति व्यवहारो नैव द्रष्टुं शक्यते। तस्मात् यद्यपि वेदसम्बन्धिनः इमे सर्वेपि पुरुषाः स्मर्यन्ते, तथापि ते वेदकर्तृत्वेन न स्मर्यन्ते इति वयम् अवश्यं वक्तुं शक्नुमः। एवञ्च अस्मर्यमाणकर्तृकत्वम् अस्ति, परन्तु तावन्मात्रेण कर्ता नास्ति इति कथं निश्चीयते इति इदानीं शङ्का उत्पन्ना खलु। तदानीम् उच्यते अवश्यस्मर्तव्यत्वे सति अस्मर्यमाणकर्तृकत्वं हेतुः। यदि कश्चित् कर्ता स्यात् तर्हि सः अवश्यं स्मर्तव्यः, न तु स्मर्यते।
इति निश्चीयते इति। तत् को हेतुः? यदि कश्चित् कर्ता स्यात् तर्हि सः अवश्यं स्मर्तव्यः इति कथनस्य किं बीजम् इति चिन्तनीयम्। तत्तु केवलम् आदरवशात् उच्यते इति न। सामान्यतः केचन किं चिन्तयन्ति, वेदे महान् आदरः प्रदर्श्यते वैदिकैः, यदि कश्चित् कर्ता स्यात् तस्मिन्नपि विषये महान् आदरातिशयो भवति, सः अवश्यं स्मर्तव्यः, परन्तु न स्मर्यते इति तावन्मात्रम् अभिप्रायः इति न। तदस्तु तदपेक्षया अपि कश्चन सूक्ष्मः अभिप्रायः तत्र वर्तते। तेनैव अन्यस्मात् वैलक्षण्यम् अस्य अवगन्तुं शक्यते। मया ह्यः उक्तं जीर्णकूपः कश्चन ग्रामीणः कूपः भवति। ग्रन्थे विद्यमान एव अयं विषयः। जीर्णकूपादौ व्यभिचारवारणाय अवश्य स्मर्तव्यत्वे सतीति इति लिखन्ति। तत्र किं विवक्षितम् इति चेत्, कश्चन जीर्णकूपः भवति। जीर्णकूपो नाम तस्य किं भवति, परिष्करणादिकं नास्ति, अथवा अस्ति इति मन्यतां। जीर्णकूपः इत्यपि नापेक्षितं, कश्चित् कूपो वर्तते, तस्य कर्ता कः इति न ज्ञायते। अत्यन्तम् आदरेण परिपाल्यमानो भवति कदाचित् कूपः। जीर्णो मास्तु, समीचीनकूपः इत्येव चिन्तयन्तु। अत्यन्तम् आदरेण परिपाल्यमानः कश्चन कूपः, तस्य कर्ता कः, कः तस्य निर्माता इति तु महता यत्नेन पर्यालोच्यमानेपि नैव उपलभ्यते। झटिति तर्हि तस्य कर्ता नास्ति इति निश्चेतुं शक्यते वा? न शक्यते। कुतः इत्युक्ते तत्र एतादृशः तर्कः तत्र कर्तुं न शक्यते। यद्यस्य कूपस्य कश्चित् कर्ता स्यात् तर्हि अवश्यं सः स्मर्येत इति तु नास्ति। यथा अयं कूपः महता आदरेण परिपाल्यते, तथा तस्य कर्तापि कुतः न स्मर्यते? नैव स्मर्यते। तस्मात् कर्ता तत्र नास्ति इति वक्तुं शक्यते वा? न शक्यते। कुतः इत्युक्ते तत्र इदं वैलक्षण्यम् अवगन्तव्यं। वेदानां विषये कूपस्य विषये च किं वैलक्षण्यम् इति चेत्, कूपः इति पदार्थः लोके किमर्थम् उपयुज्यते अस्माभिः? जलपानाय उपयुज्यते। तत्र जलपानरूपं कार्यं सम्पादयितुं कूपस्य कर्ता स्मर्तव्यः इति तु नास्ति। कूपस्य कर्तारम् अनालोच्यापि कूपस्य उपयोगः लोके सम्भवति। परन्तु वेदस्य यदि कर्ता स्यात् तम् अज्ञात्वा वेदस्य उपयोग एव न स्यात् इति कश्चन तर्कः। कुतः एवम् इति चेत्, कूपः यथा जलाहरणार्थं जलपानाय अस्माभिः उपयुज्यते, तद्वत् वेदः कस्मै प्रयोजनाय उपयुज्यते इत्युक्ते प्रमां सम्पादयितुं प्रमाणत्वेन उपयुज्यते इति वक्तव्यम्। वेदाः खलु प्रमाणत्वेन अस्माभिः उपयुज्यमानः ग्रन्थराशिः। अस्माभिः इत्युक्ते ये तत्र विश्वासवन्तः तैः तावदेव। नास्तिकान् इदानीं न आनयन्तु, नापेक्षते। इमं तर्कं कर्तुम् एतावदेव अपेक्षते अस्माकं। ये तत्र वेदेषु विश्वासवन्तः तेषाम् अयं प्रामाण्याभिमानः यः वर्तते सः नैव स्यात्। कदा? यदि तस्य कश्चित् कर्ता स्यात् सः न स्मर्यते चेत्। परन्तु लोके कथं स्थितिरस्ति, वेदवाक्येषु विश्वासवन्तः ये वैदिकाः वर्तन्ते ते तत्र साभिमानं विश्वासं कुर्वन्ति, प्रमाणत्वेन आदरं कुर्वन्ति, परन्तु अस्य कर्ता कश्चित् वर्तते इति नैव मन्यन्ते। कर्तारं तु न स्मरन्ति। ईदृशी स्थितिः तदा एव उपपद्यते, इत्युक्ते ईदृशो विश्वासः तदा एव उपपद्यते यदि तस्य कश्चित् कर्ता न स्यात्। यदि कश्चित् कर्ता स्यात् तर्हि
तम अनालोच्य एतेषां शब्दानाम् इत्युक्ते वाक्यानां प्रामाण्यविश्वासः कर्तुं नैव शक्यते। प्रामाण्यनिश्चयो नास्ति, निश्चयो न, प्रामाण्यविश्वासोऽपि कर्तुं न शक्यते। ये तत्र विश्वासं कुर्वन्ति तानेव गणयन्तु, अन्यान् त्यजन्तु। ये विश्वासं कुर्वन्ति तेषां विश्वासः वास्तविकविश्वासः खलु? सत्यं, वास्तविको विश्वासः वर्तते बहूनाम्। अयं विश्वासः कदा आरभ्य प्रवृत्तः इत्युक्ते इदमिदानीं प्रवृत्तो न, अस्माकं चरित्रं न ज्ञायते, तदपेक्षया चरित्रातीतकालादारभ्य अयं विश्वासः अनुवर्तमानो वर्तते। ये तत्र विश्वासभाजः भवन्ति, विश्वासवन्तो भवन्ति, ते विश्वासभाजः न, विश्वासवन्तः ये भवन्ति ते कर्तारं स्मरन्ति वा? नैव स्मरन्ति। ईदृशं यत् कर्तृस्मरणं तत् तदानीमेव उपपद्यते इति तस्य कर्ता न स्यात्। न स्मरामि तथापि अस्मिन् वाक्ये मम महान् विश्वासो वर्तते इत्येतादृशः विश्वासः कदापि न सम्भाव्यते इति मम कथनस्य सारांशः। यथा कश्चन ग्रन्थः, चरकग्रन्थः वर्तते, आयुर्वेदग्रन्थः। अस्मिन् ग्रन्थे येषां विश्वासो वर्तते ते किमिति विश्वसन्ति तं ग्रन्थं? कुतः विश्वसन्ति इत्युक्ते अयम् अनेन ऋषिणा कृतः ग्रन्थः, अनेन ऋषिणा नूनं मानान्तरेण विषयं ज्ञात्वा परीक्ष्य इदं शास्त्रं प्रवर्तितमस्ति, तेन सम्यक् निरीक्षणं कृत्वा मानान्तरेण अर्थं बुद्ध्वा इमानि औषधानि निर्दिष्टानि वर्तन्ते इति ज्ञात्वा तस्मिन् कर्तरि विश्वासो वर्तते। एतद् ग्रन्थकर्तरि विश्वासवशात् ग्रन्थे विश्वासो भवति। तत्रापि किञ्चित् वक्तव्यं। लौकिकेषु ग्रन्थेषु इत्युक्ते युक्तिमुखेन प्रवर्तमानेषु ग्रन्थेषु कदाचित् कर्तरि विश्वासं विनापि विश्वासो भवति। यतोहि ग्रन्थेन यदुक्तं यद् निर्दिष्टं तत् युज्यते न वा इति लोके परीक्षा कर्तुं शक्यते। चरकग्रन्थे किञ्चित् औषधं निर्दिष्टम्, इदं विरेचन औषधम् इति तत्र वर्तते, तत् भुक्त्वा विरेचनं भवति न वा इति परीक्षा कर्तुं शक्यते। यदि भवति तर्हि सम्यक् अस्ति इति तत्र विश्वासः कर्तुं शक्यते। परन्तु यदा अदृष्टार्थानि कर्माणि विधत्ते कश्चित् ग्रन्थः, अलोकसिद्धान् पदार्थान् विवृणोति कश्चित् ग्रन्थः, तस्मिन् ग्रन्थे कस्यचित् विश्वासो वर्तते चेत् स विश्वासः कदा स्यात्? तद् ग्रन्थकर्तरि विश्वासं विना न भवति। एवञ्च ग्रन्थकर्तृविश्वासाधीनः ग्रन्थे विश्वासः, अन्यथा नैव भवति इति लोके कश्चन तर्कः अस्ति एव। अयं तर्कः अबाधितस्तर्कः। एवं यदा पर्यालोच्यते तदानीं किं दृश्यते वेदस्य विषये इत्युक्ते वेदवाक्येषु महान् विश्वासः बहूनां त्रैवर्णिकानाम् अथवा शिष्टानाम् अथवा वैदिकानां महाजनानाम् अनादिकालादारभ्य अस्माकं भारतदेशे अस्ति। अयञ्च विश्वासः किं कृतः इति पृष्टे न वक्तुं शक्यते तत् वेदस्य रचयितरि विश्वासवशादिति। यतोहि वेदस्य रचयितारं ते न मन्यन्ते। एवञ्च रचयितारम् अनालोच्यापि यदि तत्र इयान् विश्वासो जायते तर्हि तस्य मूलं किं भवितुमर्हति इत्युक्ते अपौरुषेयत्वमेव मूलम् इति तर्क्यते। अयम् एकस्तर्कः। एवं विधाः अनेके तर्काः तत्र अपौरुषेयत्व निरूपणाय प्रयुज्यन्ते। वस्तुगत्या चरित्रं ये गवेषयन्ति तैः इदमपि किञ्चित् पर्यालोचयितुं युक्तम्। इदानीन्तना स्थितिः कथं वर्तते इत्युक्ते विश्वासो तथा अपौरुषेयत्वम् इत्यादिकं न गणयन्ति। तत् तावद्दूरम् अनालोच्यापि जनाः यथा गतानुगतिको लोकः इति रीत्या केचन विश्वासं भजन्ते, ते केचन तु विश्वासं न भजन्ते तावदेव। तत्र मूलम् अनालोच्यैव जनाः प्रवर्तन्ते इत्यन्यो विषयः। परन्तु यदि वस्तुगत्या विश्वासः कर्तव्यः तर्हि अपौरुषेयत्वम् आलोच्यैव विश्वासः कर्तुं शक्यते, अन्यथा विश्वासः कर्तुं न शक्यते। तत्र बाधकं किञ्चित् नास्ति इति निरूपयितुं वयं शक्नुमः। यतोहि सर्वस्याप्यस्य
एतादृश अलोकसिद्धानां पदार्थानां विषये यो व्यवहारः तस्य सर्वस्यापि परममूलभूतः कश्चन शब्दराशिः यदि अविच्छिन्नपरम्परा प्राप्तः लोकादिमारभ्य अनुवर्तमानो वर्तते इति वयं कल्पयामः तर्हि महत् सौकर्यमस्ति न केवलम् अस्माकं सौकर्यं लोकव्यवस्थां सर्वाम् उपपादयितुं सौकर्यमस्ति एतस्य अनुकरणरूपम् अन्यत् सर्वम् इति निरूपयितुं महल्लाघवमस्ति कालान्तरे ये केचन एतत् सदृशाः ग्रन्थाः देशान्तरे वा अन्यत्र समुत्पन्नाः ते सर्वेपि अस्यैव विकृतिविशेषाः इति तत् प्रामाणिकं वा अप्रामाणिकं वा अन्यो विषयः परन्तु जनान् प्रवर्तयितुं सन्मार्गे प्रवर्तयितुमिव वा अनेके ग्रन्थाः लोके समुत्पन्नाः भवन्ति तत्सर्वम् अस्यैव परममूलस्य अनुकरणं ईषदंशेन अनुकरणं विकलानुकरणं सर्वं बहुविधं भवितुमर्हति एवञ्च परममूलं किञ्चित् यदि वयम् उपस्थापयितुं शक्नुमः तर्हि अन्यत् सर्वम् एतद् आधारीकृत्य वयं समर्थयितुं शक्नुमः इति अत्र प्रपञ्चचरित्रं समग्रतया वयं परीक्ष्यापि इदम् अस्मिन् विषये निर्णयं कर्तुं शक्नुमः सर्वथा अपि इदम् आलोचनीयं बाधकं किमपि नास्ति अपौरुषेयत्वे महत् किमपि बाधकमस्ति इति जनाः चिन्तयन्ति अत एव तत्र आश्चर्यम् अनुभवन्ति अत एव मनसि न प्रविशति तत् बुद्धौ नैव आरोहति इत्यस्य कारणं किं तत् किम् इति तत्र आलोचयितुमेव बुद्धिरेव न स्वीकरोति इति जनाः आश्चर्यं वदन्ति तथा किमपि नास्ति तत्र समीपं गत्वा परीक्षा न कृता तावदेव किमिदम् अपौरुषेयत्वम् इत्यस्मिन् विषये तथा परीक्षा न कृता इत्येव कारणं तत्र जीर्णकूपस्तु तथा न कूपः इति कश्चन सावयवपदार्थः सः केनचित् विरचनीयः तद्वत् वेदोपि अनेकशब्दसमूहः तर्हि शब्दानां विरचनं कर्तव्यं खलु इत्युक्ते तादृशं विरचनं कः वारयति विरचनं नाम किम् इदानीं कण्ठताल्वाद्यभिघातेन तदुच्चारणं विरचनम् इत्युक्ते तदुच्चारणं केनापि न वारितमस्ति यथा कूपनिर्माणमिव वेदस्य यथानुपूर्व्यं वेदस्य उच्चारणं वैदिकैः क्रियते वेदाध्यापकैः क्रियते वेदछात्रैः क्रियते इदं वेदकरणमेव परन्तु इदं वेदकरणं न वेदरचनं वेदविरचनम् इत्यनेन किमुच्यते नूतनतया नूतनानुपूर्वीरचनं तत्तु प्रतिषिध्यते यत्नतः प्रतिषेध्या नः पुरुषाणां स्वतन्त्रता इति श्लोकवार्तिकम् यत्नतः प्रतिषेध्या नः पुरुषाणां स्वतन्त्रता आनुपूर्वी विरचने स्वातन्त्र्यं प्रतिषिध्यते न तु आनुपूर्वी नाम विद्यमान आनुपूर्व्याः कथनरूपम् उच्चारणं कथनरूपेण उच्चारणेनैव एतावत्पर्यन्तम् आगतः अस्ति अयं शब्दराशिः तत्रापि प्रतिपदं प्रतिवर्णं स्वराः स्वरनियमः अत्यन्तं मात्रामात्र अपरित्यागेन परिपाल्यमानः अयं नियमः स च अयं नियमः कथं केन वा पुरुषेण कर्तुं शक्यते कः तत्र कश्चित् नूतनतया किञ्चित् कुर्यात् कथम् अन्ये तत्र स्वीकुर्वन् अन्ये तत् कथं शिरसा वहेयुः इदं सर्वं नैव आलोचयितुं शक्यते एतावन्ति सङ्कीर्णानि कर्माणि कर्मजातानि कथं वा कश्चित् भावनया कर्तुं विरचयितुं शक्नुयात् यदि कश्चित् तथा कुर्यात् चेदपि कथम् अन्ये तत् स्वीकुर्युः यदि बहवः कुर्वन्ति तर्हि तेषां तदनुवर्तिनः कथं तेषाम् अनुवर्तिनः भवन्ति प्रथमतः एवञ्च एतस्य विरचनम् इति विषये यदा पर्यालोच्यते तदा इदम् अवगन्तव्यं केवलम् इदानीम् अस्माकं पुरतो विद्यमानानां केषाञ्चित् वेदानाम् इत्येव न सहस्रशः शाखाः प्रनष्टाः वर्तन्ते तत्र किं किम् आसीत् इति वयम् इदानीं वक्तुं न शक्नुमः एवं विधानाम् अनेकासां शाखानां मध्ये काश्चनैव शाखाः इदानीम् उपलभ्यन्ते इमाः अपि शाखाः कालान्तरे अध्येत्रभावे कदाचित् विनाशं प्राप्नुयुः न वक्तुं शक्नुमः गच्छति काले ह्रासदर्शनतो ह्रासः सम्प्रदायस्य नीयताम् इति वदति उदयनाचार्यः कुसुमाञ्जलौ क्रमेण ह्रासः दृश्यते किल एवमेव गतेऽपि काले ह्रासः सञ्जातो वर्तते इति ऊहितुं शक्नुमः इति तस्मात् एतावतः महतः शब्दजालस्य निर्माणं कश्चित् ऋषिः वा केचन ऋषयो वा मिलित्वा वा वैयक्तिकरूपेण वा कथं कर्तुं शक्नुयुः तत्र केन आधारेण स्वराः प्रकल्पिताः स्युः
इदानीं स्थितस्य गतिं खलु वयं स्थितिं खलु वयं गतिं खलु वयं चिन्तयामः। अयमेव स्वरः अस्यैव वर्णस्य इति कथं केनचित् नूतनतया उत्प्रेक्षितो वर्तते। तद् उत्प्रेक्षायाः किं बीजं भवति? अकस्मात् उत्प्रेक्ष्यते इत्युक्ते अकस्मात् अन्ये अन्यत् किञ्चित् उत्प्रेक्षेयुः तदस्य कथं अनेन तोलनं कथं जातं? तत्र एतावती सम्प्रतिपत्तिः कथं जाता? एतावती स्वरादिविषये एतावती सम्प्रतिपत्तिर्यदि न स्यात् तर्हि एतावत्पर्यन्तं तस्य परम्परा कथम् अनुवृत्ता वर्तते? तस्मात् एतत् सर्वं तत्र विरचनम् इत्येतद् भवति खलु वेदस्य सस्वरवेदपाठस्य विरचनम् इति यदस्ति तदेव कल्पनातीतमस्ति। अपौरुषेयत्वं तु कल्पनातीतं न, एतद् विरचनमेव कल्पनातीतम् इति आलोचयितुं शक्यते। तस्मिन् विषये वेदे विद्यमानानां पुरुषाणां का गतिः इति कश्चन प्रश्नः क्रियते। वेदे विद्यमानाः पुरुषाः भवन्तु ते चरित्रपुरुषाः इति अस्माभिः नोच्यते। तत्र तन्नामानः केचन पुरुषाः चरित्रान्तर्गताः अपि भवितुमर्हन्ति इति ज्ञातव्यं। चरित्रेण सह कथं सम्बन्धो जातः इत्युक्ते चरित्रपठनं कुर्वन्ति खलु इदानीं वेदवाक्यानि स्वीकृत्य चरित्रपठनं कुर्वन्ति। तत्र स्थितिः अन्यादृशी स्थितिः इत्युक्ते वैदिकाः ये शब्दाः वर्तन्ते तत्र कदाचित् केचन मनुष्याः तत्र परामृश्यन्ते। तन्नामानः मनुष्याः कदाचित् कालगतौ कालान्तर्गताः केचन सशरीराः जीवनं कृतवन्तः स्युः। तत् न वयं वारयामः, तदपि भवति, न भवति इति न, परन्तु जीवनानन्तरम् इदं वाक्यं विरचितम् इति परं न स्वीकुर्मः, तथा भवति। एतत्तु अस्माकं आस्तिकीं पद्धतिं ये जानन्ति ते अवश्यं ज्ञातुं प्रभवन्ति। एवं बहुत्र निरूपणीयं भवति। यथा इदानीं रामनाम इति वर्तते, राम राम इति महत् पुण्यकरं नाम इति उच्यते। इदं नाम भगवतः श्रीरामचन्द्रस्य उत्पत्त्यनन्तरम् उत्पन्नं नाम इति न मन्तव्यम्। अयं शब्दस्तु ततः प्राचीनतमः मन्त्रवद् आदृतः शब्दः। स शब्दः भगवतो रामचन्द्रस्य उपरि नामधेयं जातमिति कृत्वा तस्य महत्त्वं वर्धितमिति भवितुमर्हति। एवं रीत्या बहुत्र चिन्तनीयमस्ति। एतादृशे पद्धत्या यदा अनुसन्धानं क्रियते तर्हि चरित्रेण सम्बन्धस्तु मध्यकालीनः सोऽपि भवितुमर्हति, परन्तु चरित्रानन्तरं चरित्रं किञ्चित् उत्पन्नं तदनन्तरं वाक्यं रचितम् इति तु पद्धतिः नास्ति। यतोहि तथा कुत्रापि ग्रन्थेषु तथा निर्देशो नास्ति। वेदरहितकालः कश्चित् परामृश्यते वा कस्मिन्नपि ग्रन्थे? दूरकाले वा वेदरहितस्य कालस्य उल्लेखः कुत्रापि इतिहासे पुराणे वा अस्ति वा इति पर्यालोचयन्तु। कुत्रापि तथा कालः अस्माभिः उपलब्धुं न शक्यते। तेन इमाम् अविच्छिन्नपरम्परां मन्यामहे। तत्र बहु वक्तव्यम् उच्यते चेत् अन्यदेशस्य चरित्रं दृष्ट्वा भारतदेशस्य चरित्रं न अभ्यूहनीयम् इत्येतावन्मात्रम् एकेन शब्देन उपसंहृत्य अग्रे गच्छामः। एकं तु सूचनीयमस्ति, कैश्चित् शङ्का कृता आसीत्, यदि अनेकाः शाखाः नष्टाः स्युः, तास्वपि शाखासु अनेके धर्माः प्रतिपादिताः स्युः, तर्हि इदानीं यद्यत् किञ्चित् कर्म विहितं वर्तते तदपि पूर्णरूपेण अस्माकं हस्ते वर्तते वा इति शङ्का भवति न वा इति। इत्युक्ते उदाहरणार्थं ज्योतिष्टोमयागः इत्यस्ति। ज्योतिष्टोमयागस्य स्वरूपम् इदमेव भवितुमर्हति वा? यतोहि अनेकासु शाखासु तद्विषये भवन्ति, अङ्गानां निर्देशादिकं भवति, तत्र ताः शाखाः नष्टाः। तर्हि इदानीं यत् क्रियते तत् समग्रं भवति वा, भवति इति विश्वासः कर्तुं शक्यते वा इति काचन शङ्का। एवं याः शाखाः इदानीम् अस्माकं पुरस्ताद् वर्तन्ते ताः अपि परिपूर्णाः इति विश्वासः कर्तुं शक्यते वा इति शङ्का। एवञ्च स्वल्पमपि किञ्चित् कर्म, सन्ध्यावन्दनं वा यत्किञ्चित् क्रियते तदपि समग्रम् इति वक्तुं शक्यते वा इति इमाः शङ्काः नैव कर्तव्याः। यतोहि यद् अस्माभिः क्रियते तत् समग्रम् इति वयं विश्वासेन कर्तुं प्रभवामः। इदानीमपि अद्यत्वेपि शक्नुमः। यत्किञ्चित् अस्माभिः विश्वासेन क्रियते तत्सर्वं समग्रम् इत्येव। यथा पद्धति इदानीम् अनुष्ठीयमानं तद् अस्माभिः स्वयं कश्चित् लोपः न कृतश्चेत्, तत्र लोपो न कृतश्चेत्
तत् समग्रम् इति वयं चिन्तयितुं शक्नुमः। यस्य तु अनुष्ठानपद्धतिर्नष्टा तस्य पुनरुत्थापनं तु अशक्यं, तदपि अवगन्तव्यं। तत्र समग्रमिति कथं विश्वसिमः इत्युक्ते यद्यपि वयं न समग्रशाखादर्शिनः, परन्तु इदानीन्तनम् अनुष्ठानं यस्य कस्यापि कर्मणः अनुष्ठानं कथं प्रवर्तते इत्युक्ते ये अनुष्ठातारः ते साक्षादेव वेदशाखां दृष्ट्वा तत्र अनुष्ठानप्रकारम् अवगत्य कुर्वन्ति इति तु न, किन्तु शिष्टाचारं परिशील्य तत्र स्मृतिकाराणां वाक्यानि परिशील्य कुर्वन्ति। तर्हि स्मृतिकारास्तु सर्वशाखादर्शिनः भवन्ति इति कृत्वा कस्यचित् कर्मणः अनुष्ठानाय यावन्ति अङ्गानि तेषां सर्वेषामपि अङ्गानां तत्र निर्देशं कुर्वन्ति। तस्मात् याः काश्चन शाखाः नष्टाः स्युः तथापि क्रियमाणानां कर्मणाम् एकांशेन लोपो जातः इति तु न भवति। यतोहि प्रवृत्तानां कर्मणां प्रसिद्धानां कर्मणां समग्रतया अनुष्ठानार्थं यद्यत् ज्ञातव्यं तत्सर्वं स्मृतिकारैः सङ्गृहीतमस्ति इति विश्वासः कर्तुं शक्यते। यतोहि स्मृतिप्रणयनस्य प्रयोजनमेव तत्। समग्रतया विज्ञानं भवतु, यतः इमे तु मन्दप्रज्ञाः सकलशाखां द्रष्टुं शाखाः द्रष्टुं न प्रभवन्ति इति कृत्वा महत्या करुणया ऋषयः स्मृतिं रचितवन्तः इति मन्तव्यं। तथा च यासु स्मृतिषु यथा निर्दिष्टमस्ति तथा अनुष्ठाने सति शिष्टाचारं च परिशील्य अनुष्ठाने सति तत्र अन्यथा जातम् इति तु मन्तव्यं स्वल्प इति एकं। तथापि किञ्चित् अस्माकं मनप्रत्ययो न भवति, कानिचित् अङ्गानि लुप्तानि स्युः इति तु सम्भवति। तत्र न महान् मनक्लेशः कर्तव्यः, यतोहि नित्येषु यथाशक्तिन्यायः इति वर्तते। नित्येषु यथाशक्तिन्यायो वर्तते इति कृत्वा यद् अङ्गम् अनुष्ठानप्रकारात् सर्वात्मना लुप्तं वर्तते तस्य अननुष्ठानेपि तत्र अस्माकं वयं तु अशक्ताः। तस्मात् यथाशक्तिन्यायेन वयं प्रवृत्ताश्चेत् तत्र दोषो नास्ति इति तु एकं सम्मतिपत्रमस्ति। इदं सम्मतिपत्रं स्वीकृत्य तत्र यत्किञ्चित् प्रवर्तते तत् अनुष्ठातुं शक्यते इति। काम्येषु तथा नास्ति। काम्येषु समग्राङ्ग उपसंहारसमर्थस्यैव अधिकारः इति वर्तते इति कृत्वा काम्यानाम् अनुष्ठाने कश्चन क्लेशो भवेदेव। तत्र मास्तु काम्यानाम् अनुष्ठानं मा भूत्, तेन किं, कोऽपि दोषो नास्ति इति कृत्वा वैदिकानां कर्मणां विषये एतावदेव वक्तव्यमस्ति। तस्मात् स्मृतिकारैः सङ्गृहीतमिति कृत्वा दोषो नास्ति। यच्च स्मृतिकारैर्न सङ्गृहीतं यत्र या च वेदशाखा नष्टा तद्विषये इदानीम् इतः परं किमपि कर्तुं न शक्यते। अपि च यस्य अनुष्ठानं शिष्टाचारसम्प्रदाये नास्ति तस्य अनुष्ठानं पुनः वेदवाक्यात् उद्धर्तुं तत्रापि उपायो नास्ति। यथा इदानीम् अस्माकं वेदान्तेषु उपनिषत्सु अनेकानि उपासनानि विहितानि दृश्यन्ते। वैदिकानि उपासनानि दहरोपासनं, शाण्डिल्यविद्या इत्येवम् अनेकानि उपासनानि विहितानि दृश्यन्ते। एतेषाम् उपासनानां कथं स्वरूपम् इत्युक्ते ताः मानसक्रियारूपाः भवन्ति। यथा कायिकः यज्ञः द्रव्यमयो यज्ञः इत्युच्यते खलु गीतायां। द्रव्यमयो यज्ञः ज्योतिष्ठोमादयः भवन्ति। ते यज्ञाः अपि नित्यकाम्यभेदेन भवन्ति। एवं द्रव्यरहिताः मनोवृत्तिमयानि कर्माणि भवन्ति। तानि कर्माणि उपासनानि इत्युच्यन्ते। तान्यपि दृष्टादृष्टप्रयोजनानि भवन्ति। दृष्टं प्रयोजनमपि अस्ति, अदृष्टं च प्रयोजनमस्ति। एवं रीत्या वेदान्तेषु उपनिषत्सु विहितानि अनेकानि वैदिकानि उपासनानि भवन्ति। क्रममुक्तिफलकानि सर्वं मोक्षफलकमित्यपि नास्ति। ऐहिक अभ्युदयफलकानि, तत्र निर्गुणसाक्षात्कारफलकानि सर्वत्र अदृष्टद्वारा तेषाम् उपयोगः वक्तव्यः। तच्च मानसं कर्म इति वक्तव्यं। मानसं कर्म इत्युक्ते मानसी क्रिया इति भाष्यकारैः साक्षात् उच्यते। उपासनञ्च मानसी क्रिया इति। अत एव ताः विधीयन्ते, उपासनाः विधीयन्ते इति। तत्र यथा कायिकेन यज्ञादिकर्मणा अदृष्टद्वारा फलं भवति तथा मानसिकेनापि कर्मणा अदृष्टद्वारा फलं भवति इत्यवगन्तव्यम्। अनेन अभिप्रायेण तानि उपासनानि विहितानि भवन्ति। परन्तु तेषाम् अनुष्ठानं कुर्मः इति इदानीं कश्चित् प्रवर्तते चेत्
नैव शक्यते। यतोहि तासाम् अनुष्ठानप्रकारः प्रायेण लुप्तः। इदानीम् उपासनानि अनुष्ठीयन्ते इत्युक्ते किं भवति, तान्त्रिकाणां बहूनाम् उपासनानाम् अनुष्ठानप्रकारः उपलभ्यते। वैदिकानाम् उपनिषत्सु विहितानाम् अनेकेषाम् उपासनानाम् अनुष्ठातारो न सन्ति इति कृत्वा अनुष्ठानप्रकारो नष्टः। अनुष्ठातारो यदि न भवन्ति तर्हि अनुष्ठातुं न शक्यते। पश्यन्तु, इदानीं योगासनानि भवन्ति, तस्य अनुष्ठातारो भवन्ति इति कृत्वा इदानीम् अस्माभिः अनुष्ठातुं शक्यन्ते। शीर्षासनं नाम इत्थम् इति द्रष्टुं शक्यते। परन्तु यदि कश्चिदपि अनुष्ठाता अस्य न भवति तर्हि ग्रन्थं दृष्ट्वा कर्तुं न शक्नुमः। इत्थमेव स्थितिः तत्र सर्वत्रापि। विशिष्य अलौकिकफलकेषु कर्मसु महान् क्लेशो भवति। तत्र संकल्पप्रभृति अनुष्ठाय परिसमापनीयं चेत् नैव शक्यते। तस्मात् तादृश अनुष्ठानप्रकारस्य लुप्तत्वात् तर्हि इदानीं तेषां वाक्यानां कः उपयोगः इति न मन्तव्यं। मया तद् आरम्भे एव उक्तं, तत्र अर्धं फलं भवति, तत् पठनेनैव विचारेणैव फलं भवति इति। यद्यपि नानुष्ठीयते तथापि वाक्यार्थविचारोऽपि पुण्याय उपदिष्टो वर्तते इति अवगन्तव्यं। तद्वाक्यार्थविचारः सः परम् अस्माभिः कर्तुं शक्यते। यथा भाष्यम् उपनिषदः पठ्यन्ते, इदानीमपि पठ्यन्ते, तस्य दृष्टं फलम् अदृष्टं च भवति इति मन्तव्यम्। एवं रीत्या कर्मविधायकानामपि वाक्यानां तथैव स्थितिः इति। एवञ्च वयं तु विचारप्रियाः। अनुष्ठान अपेक्षया इदानीं विचाराय अन्यस्य तत्र द्रव्यादिसाहाय्यं नापेक्ष्यते। किञ्चित् सौकर्यमस्ति। बाह्यां सामग्रीं महतीम् अनपेक्ष्यापि बुद्धिसामर्थ्यमात्रेण वयं विचारं कर्तुं शक्नुमः इति कृत्वा वयं प्रायेण इदानीं आधुनिकाः वयं विचारप्रियाः जाताः। तेन तु न कश्चित् दोषः। यथाशक्ति अस्माभिः विचारो वा कर्तव्यः इति स्थितिरस्ति इदानीम्। अस्तु नाम एतावता वयं प्रथमं तर्कपादं परिसमाप्य अग्रे गच्छामः। एवं रीत्या सर्वेषाम् अधिकरणानां सारांशम् उक्त्वापि वयं गन्तुं न प्रभवामः। यतोहि तावन्ति सन्ति अधिकरणानि। पश्यामः, किञ्चित् दूरं गच्छामः। एवमेव अध्याये द्वितीयपादे अर्थवादाधिकरणम् इत्याद्यमधिकरणम्। अत्रैव प्रसिद्धं सूत्रं, पूर्वपक्षसूत्रम्, आम्नायस्य क्रियार्थत्वाद् अनर्थक्यमतदर्थानां तस्मादनित्यमुच्यते इति पूर्वपक्षसूत्रम्। आम्नायस्य क्रियातात्पर्यकत्वाद्, वेदस्य क्रियातात्पर्यकत्वाद् यानि अक्रियातात्पर्यकाणि क्रियातात्पर्यकाणि वाक्यानि यानि न भवन्ति तेषां क्रियासम्बन्धित्वेन अन्वयं कृत्वा तात्पर्यं वक्तव्यम् इति अत्र अस्मिन् अधिकरणे सिद्धान्तः क्रियते। तथा च अर्थवादवाक्यानां का गतिः, अर्थवादवाक्यानां धर्मे कः उपयोगः, धर्मे प्रवृत्तौ कः उपयोगः इत्येतं निरूप्यते। अन्ततो गत्वा किं भवति, मया अर्थसङ्ग्रहव्याख्यानकाले आरम्भे यदुक्तम् इत्युक्ते अर्थसङ्ग्रहपङ्क्तौ वर्तते खलु, प्राशस्त्यं बोधयति, प्राशस्त्यद्वारा इति कर्तव्यतात्वेन अन्वयति इत्युक्तं। प्राशस्त्यज्ञानं किमर्थम् अपेक्षते इत्युक्ते अन्ततो गत्वा उत्साहवर्धनार्थमित्येव। तत्र उत्साहवर्धनं अर्थवादवाक्यं पठित्वा एव भवति इति तु वस्तुगत्या नियमो नास्ति। कस्यचित् विधिवाक्यं श्रुत्वापि तावती श्रद्धा भवति, विधिवाक्यं श्रुत्वा अपि कस्यचित् प्रवृत्तिर्भवति, अर्थवादाः ज्ञातव्याः इति नास्ति। तर्हि अन्ततो गत्वा अर्थवादानां कः उपयोगः इत्युक्ते, अर्थवादानां तु उपयोगस्तु वक्तुं शक्यते, यदि सर्वस्यापि उपयोगो नास्ति खलु इति शङ्का क्रियते, तर्हि तत्रापि इत्थं निर्णीतम्, अर्थवादवाक्यैः प्राशस्त्यं ज्ञात्वा अनुष्ठानं यदि क्रियते तर्हि फलविशेषो भवति, फले अतिशयो भवति इति रीतिः। एतादृशं कल्पनं बहुत्र अस्ति। फले अतिशयो भवति इति कल्प्यते। अस्य काचन साङ्केतिकसंज्ञा अस्ति, अभ्युदयशिरस्कत्वम् इति। इमं शब्दं स्मरन्तु, अभ्युदयशिरस्कत्वम् इति भवति। अभ्युदयशिरस्कत्वम् इत्युक्ते अभ्युदये कश्चन विशेषो भवति इति। अभ्युदयः शिरः यस्य इत्युक्ते तत्र विद्यमानस्य फलस्य कश्चन अतिशयो भवति इत्येव अभिप्रायः। अर्थवादैः प्राशस्त्यं ज्ञात्वा यदा अनुष्ठीयते तदानीं
विद्यमाने फले कश्चन अतिशयो भवति इति। तथा च तादृशम् अतिशयं प्रापयितुम् अर्थवादवाक्यानाम् उपयोगः इत्येव स्थितिः वस्तुगत्या। तदपेक्षया किमपि वक्तुं न शक्यते इति निर्णीतम्। तथाविधानि अर्थवादवाक्यानि बहुलम् उपलभ्यन्ते वेदेषु। अर्थवादवाक्यानां किमपि दारिद्र्यं नास्ति। तावन्ति अर्थवादवाक्यानि उपलभ्यन्ते एकैकमपि विधिसम्बन्धितया। तत्र एतावता अर्थवादवाक्यानां प्राशस्त्यसमर्पकत्वरूपं मुख्यं प्रयोजनम् उक्तम्। परन्तु एतावता अर्थवादवाक्यानां तावदेव प्रयोजनमिति नास्ति। बहुत्र अर्थवादवाक्यानि विधिवाक्यतात्पर्यनिर्णयाय उपयुज्यन्ते इति वयं सम्यक् निरूपयितुं शक्नुमः। तादृशानि बहूनि स्थलानि भवन्ति। अर्थवादवाक्यं यद्यपि प्राशस्त्यसमर्पणाय आगतं तथापि अर्थवादेन किञ्चित् उपात्तम्। अर्थवादः यद्यपि प्राशस्त्यं समर्पयति अर्थवादः, परन्तु समर्पणाय प्रवृत्तेनापि अर्थवादवाक्येन यया रीत्या प्राशस्त्यं समर्प्यते तां रीतिं ज्ञात्वा विधिवाक्यस्य तात्पर्यं निर्णेतुं बहुत्र उपयोगः क्रियते। तत्र एकम् उदाहरणम् अस्माभिः पठितमेव। शेनेनाभिचरन् यजेत इति वाक्ये शेनपदं कर्मणो नामधेयम् इति कथं निर्णीतम्? पश्यन्तु। यथा वै शेनो निपत्य आदत्ते एवम् अयं भ्रातृव्यं निपत्य आदत्ते इति इदम् अर्थवादवाक्यं दृष्ट्वा निर्णीतम्। एवञ्च अर्थवादे विद्यमानाम् उक्तिं परीक्ष्य बहुत्र विधिवाक्यस्य तात्पर्यनिर्णयाय उपयोगः क्रियते इति एतेन बोद्धव्यम्। तस्मात् अर्थवादवाक्यानि सर्वाणि एवमेव स्तुतिं कृत्वा चरितार्थानि इति न। स्तुतिकरणायैव तानि वाक्यानि प्रवृत्तानि, परन्तु एतादृशाः अवान्तराः उपयोगाः अनेके क्रियन्ते। इदं प्रसिद्धम् एकम् उदाहरणम्। अक्ताः शर्कराः उपदधाति तेजो वै घृतम् इति एकं स्थलम्। अक्ताः शर्कराः उपदधाति। शर्कराः इति शब्देन पाषाणविशेषाः उच्यन्ते। तत्र अञ्जनम् इति एका क्रिया विधीयते। अञ्जनम् इति। अञ्जनं नाम द्रवद्रव्येण कर्तव्या काचन क्रिया। इयं क्रिया तर्हि द्रवद्रव्येण कर्तव्या इति क्रियायाः स्वरूपं दृष्ट्वा सामर्थ्यमात्रेण निर्णेतुं शक्यते। परन्तु किं तत् द्रवद्रव्यम् इत्युक्ते स्वभावतः यद् द्रवद्रव्यं जलं तदेव भवतु इति कश्चित् चिन्तयेत्, अथवा क्षीरं यत्किमपि भवति। द्रवद्रव्याणि बहूनि सन्ति। तर्हि अनियमेन यत्किञ्चित् द्रवद्रव्यम् आदाय अञ्जनं कर्तव्यम् इत्येवं प्राप्ते तथा न इति निर्णीयते। कथम् इत्युक्ते तेजो वै घृतम् इति अर्थवादः। तेजो वै घृतम् इति घृतस्य स्तुतिं करोति अर्थवादवाक्यं। तर्हि अर्थवादवाक्येन क्रियमाणा घृतस्तुतिः तदा एव सङ्गच्छते कदा अस्मिन् विधिवाक्यस्य घृतेन सह सम्बन्धो यदि स्यात्। यद्यनेन घृतं न विधीयते तर्हि घृतस्य स्तुतिः किमर्थं कर्तव्या अर्थवादवाक्येन? तस्मात् घृतस्तुत्यन्यथानुपपत्या किं निश्चीयते? अञ्जनसाधनीभूतं तद् द्रवद्रव्यं घृतमेव इति निश्चीयते। एवं विधानि बहूनि स्थलानि न्यायाः प्रदर्शिताः वर्तन्ते। तस्मात् अर्थवादवाक्यं केवलं स्तुत्यर्थमेव तस्य तथा किं भवति निष्प्रयोजनम् इति तु न मन्तव्यम् इति एकः अंशः स्मार्यते। तस्य अनेकानि उदाहरणानि प्रदातुं शक्यन्ते। केवलं तत्र ईदृशरीत्या चिन्तयितुम् अवकाशो वर्तते इति एतावन्मात्रं प्रदर्श्य अग्रे गच्छामि। अनन्तरं विधिवन्निगदाधिकरणं हेतुवन्निगदाधिकरणम् इति द्वयम् अधिकरणद्वयं केषाञ्चित् अर्थवादानां विमर्शात्मकं भवति। तत्र वेदे बहूनि अर्थवादवाक्यानि प्रायेण फलमिव बोधयन्ति। फलवन्निगदानि भवन्ति। वस्तुगत्या फलं न तत्। अंगे फलश्रुतिरर्थवादः स्यात् इति। अंगस्य स्तुतिर्न अंगस्य फलं नास्त्येव। अंगानुष्ठानस्य स्वतन्त्रं फलं नास्ति। अंगानुष्ठानं किमर्थं क्रियते इत्युक्ते कर्म साद्गुण्याय एव क्रियते। कर्मणः साद्गुण्याय। साद्गुण्यं नाम किं? साद्गुण्यं नाम यैः गुणैः, गुणो नाम अंगम्, यैः गुणैः ये उपकाराः प्राप्तव्याः तेषाम् उपकाराणां सर्वेषां प्राप्तौ सत्याम् अंगसाद्गुण्यम् इत्युच्यते। तर्हि क्रतोः साद्गुण्याय एव अंगानि विहितानि भवन्ति इति कृत्वा अंगानां
अङ्गानां पृथक् फलं नापेक्ष्यते तस्मात् अङ्गस्य विषये यत्किमपि फलम् उच्यते चेत् तद् अफलं फलवत् सन्निधौ अफलं तदङ्गम् इति कश्चन न्यायः तदङ्गमिति निश्चेतुं शक्यते कदाचित् फलश्रवणेन फलवतः सन्निधौ अन्यत्र फलं यदि श्रूयते तद् अङ्गमिति निश्चेतुं शक्यते अङ्गमिति निश्चितं मानान्तरेण चेत् तत्र यत् फलश्रवणं तद् फलश्रवणम् अर्थवादः इति निश्चेतुं शक्यते एवं रूपेण कः न्यायः मया पुनः वक्तव्यः इदं फलवत् सन्निधौ अफलं तदङ्गम् इति फलवतः सन्निधौ अफलं तदङ्गम् इति कश्चन न्यायः अन्यः न्यायः अङ्गे फलश्रुतिरर्थवादः स्यात् इति इदं जैमिनीयं सूत्रमेव अङ्गे या फलश्रुति अङ्गविषये यत् फलश्रुतिरस्ति सा अर्थवादो भवति इति यतोहि अङ्गं नाम गुणः अप्रधानो भवति साद्गुण्यम् इत्युक्ते सकलगुणैः कर्तव्यः उपकारः तस्य पूर्तिः इत्यर्थः गुणशब्दः अङ्गपरतया प्रयुज्यते इति बहुभिः न ज्ञायते लोके अत एव इमं सम्प्रदायम् अज्ञात्वा वाक्यस्य अर्थम् अन्यथा योजयन्ति गीतायां श्रेयान् स्वधर्मो विगुणः इति वर्तते परधर्मात् स्वनुष्ठिताः अस्य वाक्यस्य अर्थं बहवः कथं वदन्ति इत्युक्ते विगुणोऽपि स्वधर्मः विगुणः इत्यस्य तत्र गुणरहितः गुणशब्दस्य लोके यः गुणः तम् अर्थं गृहीत्वा गुणशून्यः इत्युक्ते क्वालिटी इत्यर्थे गुणशब्दः प्रयुज्यते खलु लोके तर्हि तत्र क्वालिटी रहितः इत्यर्थे विगुणः इति शब्दं योजयित्वा स्वधर्मः विगुणश्चेदपि सः अवश्यम् अनुष्ठेयः इति गीताकारेण उक्तम् इति वर्णयन्ति एवम् अर्थो नास्ति यतः गुणशब्दः अङ्गे प्रसिद्धः अङ्गम् इत्यर्थः एवञ्च विगुणः इत्यस्य कोऽर्थः स्वस्य कृते कर्तव्यत्वेन विहितं यत् कर्म तत् सकलाङ्गपूर्णतया कर्तुं न शक्यते चेदपि यथाशक्तिन्यायेन तदाचरणम् उचितम् किमपेक्षया स्वस्य कृते विहितं यत् कर्म न भवति तस्य सकलाङ्गपूर्णतया करणापेक्षया इत्यर्थः तत्र गुणदोषयोः सम्बन्धः एव नास्ति अङ्गपरिपूर्णतया करणम् अङ्गपरिपूर्णतां विना करणम् इति द्वयं तत्र विवक्षितमस्ति इति ज्ञातव्यम् एवञ्च अङ्गमित्यर्थे अयं शब्दः दर्शनेषु प्रसिद्धः विशिष्य कर्मसम्बन्धितया यदा उच्यते विगतः गुणः यस्मादिति विगुणः इत्यर्थे योजयन्ति गुणशब्दस्य विग्रहस्तु स एव विगतो गुणः इत्युक्ते गुणशब्दस्य अङ्गमित्यर्थः इति बोद्धव्यं न तु अन्य लोकप्रसिद्धः अर्थः इति अनन्तरं अर्थवादानां स्वरूपद्वयं तत्र दर्शितं विधिवन्निगतः हेतुमन्निगतः इति हेतुमन्निगतः एवं रीत्यापि बहवः अर्थवादाः वेदे भवन्ति हेतुमन्निगतः इत्युक्ते हेतुं प्रदर्शयन्तीव बहूनि वाक्यानि एकैकस्यापि विधेः विधिं कृत्वा तत्र किमर्थं तथा कर्तव्यम् इत्युक्ते एतदर्थं तथा कर्तव्यम् इत्येवं रीत्या वाक्यानि भवन्ति इमानि वाक्यानि प्रायेण अर्थवादरूपाण्येव भवन्ति तेषाम् अर्थवादत्वनिर्णयाय एकम् अधिकरणम् अनन्तरं मन्त्रप्रामाण्यं निरूप्यते मन्त्रस्य कथम् उपयोगः इत्यादि विषये अस्माभिः यद्यत् अत्र निरूपितं तदपेक्षया बहु तत्र वर्तते मन्त्राधिकरणम् इत्युच्यते एतावता द्वितीयोऽपि पादः समाप्यते अनन्तरं तृतीयपादं वयं गच्छामः प्रथमाध्याये तृतीयपादः स्मृतिपादः इति उच्यते स्मृतिः शिष्टाचारः एतद्वयं तत्र परीक्षितं स्मृत्यधिकरणं विरोधाधिकरणम् इत्येवं रूपाणि अधिकरणानि तत्र भवन्ति अस्मिन्नेव पादे स्मृत्यधिकरणे स्मृतीनां श्रुत्यनुसारित्वेन प्रामाण्यम् इति निर्णीतं स्मृतीनां कथं प्रामाण्यम् इत्युक्ते श्रुत्युक्त अर्थानुसारित्वेन प्रामाण्यम् इत्यत्रैव स्मृत्यधिकरणे निर्णीतं तदनन्तरं विरोधाधिकरणम् इत्यधिकरणम् अस्ति तस्मिन् अधिकरणे किं निर्णीतम् इत्युक्ते श्रुतिविरुद्धा स्मृतिर्यदा भवति तदानीं सा स्मृतिः श्रुतिं न कल्पयति सा स्मृतिः अप्रमाणत्वेन उपेक्ष्यते इति निर्णीयते प्रथमाधिकरणे स्मृतयः सर्वाः अपि तत्र अनेके अंशाः निरूपिताः स्मृतिप्रणयनस्य प्रयोजनं किं बहवः विषयाः तत्र निरूप्यन्ते स्मृतीनां विषये अवश्यम् अस्माभिः ज्ञातव्याः अनेके अंशाः तत्र निरूप्यन्ते तत् केषुचित् मीमांसाग्रन्थेषु नोपलभ्यते यतः
अत्यन्तं संक्षेपेण पङ्क्तिद्वयेन अधिकरणम् अयं पूर्वपक्षः अयं सिद्धान्तः इति विलिख्य स्थाप्यते। तावन्मात्रेण तत्रत्य विचारः समाप्तः इति न। तत्र प्राचीनग्रन्थाः द्रष्टव्याः। खण्डदेवाचार्यैरपि कौस्तुभादिग्रन्थेषु अनेके अंशाः तत्र निरूपिताः। स्मृतीनां गतिः कथं भवति, काः स्मृतयः भवन्ति, तत्र कुत्र मूलभूतं श्रुतिं कल्पयति, कुत्र न भवति, स्मृतीनां सर्वासां वेदमूलकत्वम् इत्यस्ति वा इत्यादिकं सर्वं चिन्तितं। स्मृतीनां सर्वासां वेदमूलकत्वम् इति नियमः नास्ति, तदपि अवगन्तव्यम्। सर्वाः स्मृतयः वेदमूलकाः मूलिका इति तु नियमो नास्ति, तथा नोक्तं। कथं तर्हि उक्तम् इत्युक्ते स्मृतयः सर्वापि स्मृतिः इति शब्देन ऋषिप्रणीतं वाक्यमुच्यते। तत्र ऋषिप्रणीतानां वाक्यानां किञ्चिन् मूलकत्वम् इति नियमो भवति। तत् सति सम्भवे सन्मूलकत्वम् इत्युक्ते प्रामाणिकं किञ्चित् मूलं भवति इति कल्पयितुं युक्तं। यदि तत्र बलवत् बाधकं नास्ति तर्हि प्रामाणिकं किमपि मूलं स्मृतीनाम् अस्ति इत्येव कल्पनीयम् इति निश्चयः कृतः। तत् प्रामाणिकं यत् मूलं भवति तत् मूलं श्रुतिरेव भवति इति नियमो नास्ति, किन्तु युक्तिरपि भवति, प्रत्यक्षमपि भवति। एवं प्रत्यक्षमूलिका इयं स्मृतिः न तु श्रुतिमूलिका, युक्तिमूलिका इयं स्मृतिः न तु श्रुतिमूलिका इति एवं लिख्यते। यथा आयुर्वेदादिस्मृतयः युक्तिमूलकाः इति लिख्यते। यतः आयुर्वेदशास्त्रे यत्किञ्चित् विधीयते तत् युक्त्या परीक्षितुं शक्यते। लौकिक्या युक्त्या परीक्षणार्हं यत्किञ्चित् उपदिश्यते तत्र वेदमूलकत्वं वक्तव्यमिति नास्ति, कोऽपि नियमो नास्ति। वेदेन उच्यते चेदेव तत् स्वीकार्यं भवति इति कोऽपि नियमः अस्माकं नास्ति। परन्तु यत्किञ्चित् युक्त्या उपलब्धुं न शक्यते तत्रापि शिष्टपरिगृहीतत्वमस्ति। यथा वेदवत् आदरः तत्र दृश्यते तादृशं यत्किञ्चित् स्मृतिकारैरुच्यते तत् श्रुतिमूलकमिति वक्तव्यम्। प्रायेण धर्मविषये अदृष्टद्वारा फलजनकानां कर्मणां विषये यत्किञ्चित् विधीयते तत्सर्वं श्रुतिमूलकमिति वक्तव्यम्। युक्त्या यत् निर्णेतुं न शक्यते तादृशे विषये यत् वदति इत्युक्ते जगत्कारणं किम् इति कश्चन विचारः। जगत्कारणं किमित्यस्मिन् विचारे साक्षात् अस्माकं युक्तिः प्रवर्तयितुं न शक्यते। यत्किञ्चित् प्रवर्तयितुं शक्यते तदुपरि अन्या युक्तिर्भवति। तदेव उक्तं ब्रह्मसूत्रकारैः तर्काप्रतिष्ठानाद् अन्यथा न मेयमिति चेत् एवमप्यविमोक्षप्रसङ्गः इत्येकं सूत्रम्। तत्र तर्काणाम् अप्रतिष्ठितत्वम् इति भूषणमित्युक्तम्। न च तर्हि एतावता प्रतिष्ठितस्तर्क एव नास्ति इति तथाभिप्रायो न। सर्वोऽपि तर्कः निष्फलः उपरि तर्काणां सम्भवात् इति अभिप्रायो न। तर्कास्तु कर्तुं शक्यन्ते, उपरि तर्काः भवन्ति। तदुपरि तर्कः यदि न उपलभ्यते तर्हि सः तर्कः प्रतिष्ठितः इति कर्तुं शक्यते। प्रतिष्ठितस्तर्को भवति न भवति इति न, तस्मिन्नेव अधिकरणे निरूपितं। परन्तु किमुच्यते इत्युक्ते केषुचित् विषयेषु तर्को न प्रविशति तादृशाः विषयाः भवन्ति। यथा अतिगम्भीरमिदम् आत्मयाथात्म्यं न केवलेन तर्केण अभ्यूहितुं शक्यते। तादृशे विषये तर्हि वेदस्य परममूलत्वं वक्तव्यम्। एवञ्च पुरुषार्थाः ये भवन्ति अस्माकं धर्मार्थकाम मोक्षरूपाः तस्मिन् विषये यत् किञ्चित् युक्त्या निरूपयितुं न शक्यं तत्सर्वं वेदेन बोधनीयम् इति अस्माकं अपेक्षा वर्तते। अत एव धर्मब्रह्मणि वेदैकवेद्ये इति संक्षेपेण उच्यते चेत् धर्मः ब्रह्म एतद्द्वयमेव वेदैकवेद्यमस्ति। तस्मिन् विषये यच्च यावच्च वक्तव्यं सर्वं वेदेन उक्तं चेत् पर्याप्तं। तदपेक्षया अधिकं वेदेन वक्तव्यम् इति किमपि नास्ति। तस्मात् यत् वेदातिरिक्तप्रमाणेनापि बोद्धुं शक्यते तस्मिन् विषये आर्षमपि वचनं वेदमूलकम् इति अपेक्षा नास्ति, युक्तिमूलकं भवितुमर्हति। तत् युक्त्या परीक्षितुं शक्यते। तस्य सर्वस्यापि मूलं वेदे महता यत्नेन अन्वेष्टव्यमिति वा तदनुसारेण वेदवाक्यानि बलात्कारेण व्याख्येयानि इति वा अपेक्षा नास्ति। इदानीं च ये धर्माः उपलभ्यन्ते ते सर्वे इदानीम् उपलभ्यमाने वेदे विद्यते इति परीक्षार्थम् आरभ्य महता यत्नेन शब्दपीडनं कृत्वा वैदिकानां शब्दानां पीडनं कृत्वा यथा कथञ्चित् अर्थमुक्त्वा व्याख्यानं कर्तव्यम् इति व्यसनिता नास्ति। तादृशी व्यसनिता मा भूत्। यतोहि पूर्वोक्तरीत्या अनेकाः शाखाः लुप्ताः वर्तन्ते, तासु कुत्रचित् स्यात् इति कल्पयितुं शक्नुमः। यदि अविच्छिन्नशिष्टाचारपरम्परायां किञ्चित् अस्ति, स्मार्तं वा आगमिकं वा वैदिकं वा किञ्चित् कर्म वर्तते, तस्य विषये वेद एव मूलत्वेन वक्तव्यः इति।
वेद एव मूलत्वेन वक्तव्यश्चेदपि इदानीम् उपलब्धस्य वेदस्य मूलत्वं परिकल्पयितुं यत्नो मा भूत् इति। अन्ततो गत्वा अस्माकं वाक्यार्थनिर्णये या मर्यादा परिपाल्यते साम्प्रदायिकैः सा श्रद्धेया इति परममुख्यम्। यदि स्वेच्छया वाक्यानाम् अर्थं वक्तुम् आरभ्यते तर्हि न किञ्चित् ततः सिद्ध्यति। यतः ये नियमाः तत्र शाब्दनियमाः परिपाल्यन्ते, वाक्यार्थनिरूपणनियमाः ये परिपाल्यन्ते, तान् नियमान् अनुसृत्य यदि वाक्यार्थं वर्णयामः तावता एव तथा सत्येव वाक्यानां प्रामाण्यं सिद्ध्यति, अन्यथा वाक्यानां प्रामाण्यं नैव सिद्ध्यति। तस्मात् तत्र श्रद्धा कर्तव्या इति वदन्नस्मि। इतः परं बौद्धादिस्मृतीनां तदपि स्मृतिरेव इति स्वीकृत्य स्मृतितुल्यत्वात् स्मृतिः इत्युच्यते। स्मृतितुल्यत्वेनापि कुत्रचित् स्मृतित्वेन व्यवहारो भवति। कुत्रचित् तत्र ब्रह्मसूत्रभाष्ये कृताप्ते अनुशयवान् दृष्टस्मृति यथैव मनेवञ्च दृष्टस्मृतिभ्यां यथैव मनेवञ्च इत्येकम् अधिकरणं द्वितीयाध्याये भवति। तत्र तृतीयाध्याये भवति। तत्र कल्पतरुकारैः कालिदासवाक्यम् उद्धृत्य लौकिकस्मृतिः इत्युक्तम्। यदुक्तं लौकिकस्मृतौ इति कालिदासवाक्यं लौकिकस्मृतिः इति महता आदरेण कल्पतरुकारैः व्यवहृतमस्ति। तद्वत् बौद्धवाक्यं स्मृतितुल्यम् इति रीत्या स्वीकृत्य पूर्वपक्षः कृतः। बौद्धवाक्यस्यापि स्मृतित्वेन प्रामाण्यं भवति न वा इति। बौद्धवाक्यानां प्रामाण्यतः तत्रापि अदृष्टविषये किमपि उच्यते। चैत्यवन्दनम् अदृष्टद्वारा फलं करोति इति वदति बौद्धः। बुद्धेन मूलपुरुषेण किमुक्तम् इति वयं न जानीमः। इदानीं वयं यद्यद् वदामः सर्वं बौद्धानाम् उक्तिः। बौद्धैः यदुक्तं तदेव वयं जानीमः। तदेव मूलपुरुषेणापि तदेव उक्तं स्याद्वा न वा वयं न जानीमः। इदानीं वयं बौद्धमतम् इति बौद्धैः बुद्धानुयायित्वेन प्रतिष्ठितैः पुरुषैः यत्किञ्चित् ग्रन्थे लिखितं तदादाय वयं प्रवर्तामहे। तत्रापि अदृष्टार्थानि बहूनि कर्माणि विहितानि दृश्यन्ते। तेषां कर्मणां का गतिः इति विचारः कृतः। तदपि धर्मे प्रमाणं भवति वा इत्युक्ते तत्र वेदविरुद्धत्वात् न भवति इत्युक्तं। वेदमूलकत्वं नास्ति इति निश्चीयते। कथं वेदमूलकत्वं नास्ति इत्युक्ते काचन शाखा बुद्धेन दृष्टा स्यात् न इति त्वया कथं वक्तुं शक्यते इत्युक्ते बुद्धेन दृष्टा न वा इति अस्माभिः न चिन्तनीयं। यतोहि बुद्धः स्वयं बुद्धो वा बौद्धो वा सः स्वयं वेदः अप्रमाणम् इति लिखति न वा। तेनैव ज्ञायते वेदप्रामाण्यं स्वीकृत्य इदं न लिखितम् इति। वेदप्रामाण्यम् इति नाभ्युपगम्यते तर्हि अदृष्टार्थेषु विषयेषु यद्यदुच्यते सर्वम् अभित्तिचित्रायितं भवति। तस्य प्रामाण्यं नैव ग्रहीतुं शक्नुमः। यतः बुद्धेः गोचरं न भवति। तस्मात् स्वयं परिकल्पयितुं न शक्यते अदृष्टविषये इति कृत्वा तत् अनुकरणमात्रेण कृतम् इत्येव कल्पयितुं शक्यं। यतोहि अनुयायिनः प्रवर्तनीयाश्चेत् सर्वोपि जानाति। अनुयायिनः प्रवर्तनीयाश्चेत् केवलं तत्त्वकथनमात्रेण ते न प्रवर्तन्ते। तेषां किमपि अनुष्ठानपद्धतिरपेक्षते। तदर्थं किं कर्तव्यं तर्हि वेदस्य प्रामाण्यं तु न स्वीकुर्मश्चेत् तत् सदृशं किमपि उपदेष्टव्यम्। उपदिश्यते। ये तत्र भक्ताः भवन्ति ते अनुसरन्ति, शिरसा वहन्ति, कुर्वन्ति। तावता तत्र सम्प्रदायप्रवर्तनं भवति इति कृत्वा बौद्धसम्प्रदायः एवं प्रवृत्तः इति वयम् ऊहितुं शक्नुमः। एवञ्च यदा परममूलत्वेन वेदो भवति तदा तदनुकरणमात्रेण अन्यत् सर्वम् अन्यानि सर्वाणि प्रस्थानानि सिद्ध्यन्ति इति वयं कल्पयितुं शक्नुमः इति। यदा परममूलत्वेनापि इदं न परिकल्प्यते तदानीमेव महान् क्लेशो भवति। तस्मादेव अपौरुषेयत्वं समर्थनीयम् इति पूर्वमुक्तम्। एवञ्च परममूलं यदा अस्माकं वेदराशिः वर्तते तर्हि तत्र अनेके अनुष्ठानपद्धतयो भवन्ति। ये केचन तं सम्प्रदायं त्यक्त्वा बहिर्गच्छन्ति तेपि किं कुर्वन्ति तत् सदृशं किमपि आयोजयन्ति अनुयायिनां कृते इत्येतावता सर्वम् उपपद्यते। इत्येवं रीत्या बौद्धसम्प्रदाये स्थितानां कथं धर्मे प्रामाण्यं नास्ति इत्येतत् तत्र उपपादितं भवति। तस्मात् तदर्थमपि अधिकरणं विरचितं वर्तते इति वदन्नस्मि। इदमपि एकं चिन्तितं यत्किञ्चित् वेदेन उक्तं तदपि बौद्धेन उच्यते खलु। वेदेन नोक्तं तद् बौद्धेन उच्यते, वेदविरुद्धम् उच्यते, तत्सर्वं त्यज्यताम्। वेदसम्मतमपि किञ्चित् बौद्धेन उच्यते
तत् स्वीकर्तुं शक्यते वा इति कश्चन विचारः अग्रे कृतः। तदपि न स्वीकर्तुं शक्यते। तत् किमिदं महत् दौष्ट्यं बौद्धः वेदानुकूलं किञ्चित् वदति तदपि न स्वीक्रियते वा त्वया इत्युक्ते तत्र अहिंसादिकं वेदेन मा हिंस्यात् सर्वभूतानि इत्युक्तं तत् बौद्धेनापि अङ्गीक्रियते अहिंसा महते पुण्याय कल्पते इति सः स्वीकरोति तस्मिन् अंशे एकदेशेन प्रामाण्यं स्वीकर्तुं शक्यते वा इत्युक्ते तत्रापि इदमेव उक्तम् अहिंसा विधीयते इत्येतावन्मात्रेण तस्य धर्मे प्रामाण्यं बौद्धवाक्यानां धर्मे प्रामाण्यं स्वीकर्तुं न शक्यते। यतोहि वेदं परममूलत्वेन अङ्गीकृत्य यः अहिंसां विधत्ते तदेव स्वीकर्तुं शक्यते। वेदप्रामाण्यं परित्यज्य यः अहिंसां वदति सा अहिंसा प्रमाणत्वेन न स्वीकर्तुं शक्यते इति। यतोहि वेदप्रामाण्यम् अङ्गीकृत्य क्रियमाणस्यैव अधिष्ठार्थत्वं न तु अन्यस्य इति। अन्यस्य तु यत्किञ्चित् फलं भवति न भवति न, परन्तु वैदिकधर्मः इति अयं स्वीकर्तुं न शक्यते। अपि च सा अहिंसा वैदिक अहिंसा तो भिन्ना। सा तु अहिंसा अत्यन्तविलक्षणा बौद्धैः जैनैः इत्यादिभिः प्रवर्तिता या अहिंसा वर्तते सा अहिंसा अत्र न आद्रियते। तत्र तु कथं भवति श्वासोच्छ्वासोऽपि क्लिष्टकरः न कर्तव्यः इति रीत्या अहिंसाशास्त्रं गच्छति, तावद्दूरं गच्छति। अगत्या कथञ्चित् श्वासोच्छ्वासः क्रियतां तदपेक्षया अधिकं किमपि न कर्तव्यम्। एवं रीत्या अहिंसाशास्त्रं विशिष्य जैन मार्गे गच्छति। बौद्धास्तु पश्चात् काले सर्वं त्यक्तवन्तः। इदानीं बौद्धस्मृतिः इति शब्दः सूत्रकारेण नोक्तम् इति चिन्तयामि। किञ्चित् द्रष्टव्यं तत्रत्यं सूत्रम् इदानीं मम बुद्धौ नास्ति, द्रष्टव्यं नास्ति इत्येव चिन्तयामि। शबरस्वामिना तु उक्तमस्ति शाक्यादिस्मृतीनाम् इति। इत्युक्ते स्मृतिशब्दः कथं प्रयुक्तः इत्युक्ते किञ्चित् मूलं स्मृत्वा किञ्चित् लिखति एतावन्मात्रेण स्मृतिशब्दः प्रयुक्तः तावदेव। शाक्यस्मृतिः इति उच्यते। शाक्यस्मृतिः शाक्यः इति शब्दः बुद्धः इत्यर्थे। बुद्धात् पूर्ववर्ती खलु भगवान् जैमिनिः इति भवितुमर्हति इत्येव चिन्तयामि। जैमिनिस्तु बुद्धात् पूर्ववर्ती भवितुमर्हति, परन्तु शबरस्वामी तु अवश्यं बुद्धात् परवर्ती एव, सन्देहो नास्ति। जैमिनिस्तु बुद्धात् पूर्ववर्ती भवितुमर्हति इति मन्ये। तत्रापि निर्णयो नास्ति, यतोहि जैमिनेः बादरायणस्य च समानः कालश्चेत् क्लेशो भवति। यतः बादरायणस्तु साक्षात् तत्र बौद्धखण्डनाय अधिकरणानि रचयति। बादरायणस्तु साक्षात् बौद्धखण्डनाय, बादरायणस्तु व्यासो वा न वा इति अहं न जानामि। इदानीं पुराणकालः अन्यः स्यात्, परन्तु सूत्रकारो यः बादरायणः ऋषिः स तु बौद्धात् परवर्ती इति अवश्यं वक्तव्यं। यतोहि स यद्यपि बुद्धशब्दं न प्रयुङ्क्ते, परन्तु बौद्धमतनिराकरणाय अधिकरणानि प्रणयन् तत्र बुद्धात् परवर्तित्वं ज्ञापयति सः। परन्तु जैमिनिस्तु साक्षात् बुद्धनिराकरणाय अधिकरणं किमपि न रचयति। भाष्यकारो वदति शबरस्वामी तावदेव। एतादृशविषये आलोचनीयं भवति तर्हि इति। तत्र बौद्धस्य अहिंसायां तत्र किं भवति, हिंसा हिंसा इत्यनेन तत्र यत्किञ्चित् पीडनं सर्वं हिंसा इति स्वीकृत्य तद्वशात् अनेकाः विद्याः अस्माकं भारतदेशे नष्टाः इत्यपि वर्तते। यथा आयुर्वेदशास्त्रे शस्त्रक्रिया आसीत्, सापि हिंसा इत्यनेन गृहीता। एवं रीत्या अनेकत्र प्रणाशो जातः इति बौद्धहिंसायाः प्रसारेण इति। परन्तु वैदिकी अहिंसा इत्युक्ते द्रोहस्तु न कर्तव्यः इति भवति। मनसा कर्मणा वाचा परेषां द्रोहो न कर्तव्यः इति तु सर्वेषां सम्मतं, तत्र का वा शङ्का। परन्तु तस्य प्रवर्तनपथे कथं भवति इत्युक्ते किञ्चित् वैलक्षण्यं भवति। केचन द्रोहाः कदाचित् कर्तव्याः अपि भवन्ति, परन्तु ते द्रोहाः द्रोहत्वेन न गण्यन्ते। यतः अन्ततो गत्वा यदि हिताय कल्पते तर्हि सः द्रोहः इति नैव गण्यते इति। यथा बालानां ताडनं कर्तव्यं, ताडनम् एकया दृष्ट्या पीडैव, परन्तु सा पीडा द्रोहशब्देन नोच्यते। कुतः इत्युक्ते हिताय कल्पते इति। एवञ्च या पीडा हिताय कल्पते सा पीडा हिंसा इति शब्देन नोच्यते इति कृत्वा सा सर्वापि विहितहिंसा इति गृह्यते।
तर्हि अविहितहिंसा या भवति का भवति इत्युक्ते केवलं स्वकीयरागद्वेषवशात् परस्य द्रोहकरणं सा अविहितहिंसा भवति। तस्मात् तत्रैव पापहेतुत्वम् इति रीत्या वैदिको मार्गः प्रवृत्तः। तत्र मया इदं तु बहूनां आश्चर्यास्पदं भवति। तत्र वैदिकेषु यज्ञेषु अनेकत्र प्राणिहिंसा वर्तते। हिंसामयो यज्ञः, तस्मात् यज्ञेषु महत् वैराग्यं बहूनाम् उत्पन्नं भवति। तत् स्यात् सम्भाव्यते, परन्तु तत्र वेदस्य अभिप्रायः कः इति तु अस्माभिरवगन्तव्यम्। एतद् दृष्ट्वा एव चरित्रकाराः कथं चरित्रं रचितवन्तः इति चेत् वेदस्तु अत्यन्तं निष्करुणः, यतोहि हिंसामयान् यज्ञान् विधत्ते, अतः वेदः अत्यन्तं निष्करुणो वर्तते, कारुण्यं तत्र नास्ति। पश्चात् बुद्धः महान् करुणामयः आगतः अवतीर्णः, तेन तु करुणा पाठिता, तदीयां करुणां स्वीकृत्यैव पश्चात् वेदान्तादिशास्त्राणां प्रगतिर्जाता। पश्चात् क्रमेण हिंसामयाः त्यक्ताः, यज्ञाः त्यक्ताः, यज्ञा एव त्यक्ताः, द्रव्यमया यज्ञा एव त्यक्ताः, ज्ञानमयाः यज्ञाः आरब्धाः इत्यादिकं चरित्रं रचयन्ति। परन्तु अत्र किञ्चित् आलोचनीयं भवति। यदि एवं स्यात्, वेदस्य कारुण्यं नास्ति, हिंसामयान् यज्ञान् विधत्ते, वेदस्य कारुण्यं नास्ति, बुद्धः आगत्य करुणाम् उपदिदेश, बुद्धः आगत्य करुणाम् उपदिदेश न वा इति पश्चात् आलोचयामः। परन्तु तत्र अस्मिन् चरित्ररचने कश्चन क्लेशो भवति। बुद्धेन उपदिष्टा या करुणा सा पश्चात्तनैः स्वीकृता न वा इति पर्यालोचनीयम्। नैव स्वीकृता इति प्रदर्शयामि। यदि स्वीकृता स्यात् तर्हि वेदान्तशास्त्रे एतेषां यज्ञाङ्गत्वेन क्रियमाणानां प्राणिवधानां पापहेतुत्वम् उक्त्वा प्रतिषेधः कर्तव्यः आसीत्। तथा तु न क्रियते। भगवान् बादरायण एव साक्षात् सूत्रं रचयति, अशुद्धमिति चेत् न शब्दादिति। यज्ञहिंसा पापं जनयति इति न मन्तव्यं। शब्दो वर्तते खलु, विधिरस्ति खलु इति। कस्मिन्नपि दर्शने यज्ञहिंसा निन्दिता इति नैव दृश्यते। न्यायशास्त्रग्रन्थान् पश्यन्तु, मीमांसाशास्त्रग्रन्थान् पश्यन्तु, वैशेषिकग्रन्थान् पश्यन्तु, साङ्ख्यग्रन्थेषु किञ्चिदिव तत्र वैमत्यं प्रदर्शितम्। ईषत् पापमपि भवति, परन्तु तत् पापम् अत्यन्तं न्यूनं, तदपेक्षया महत् पुण्यं भवति इति कृत्वा हिंसा सह्यते इति साङ्ख्येन उक्तम्। साङ्ख्यस्य तत्र किञ्चित् मतवैलक्षण्यमस्ति। साङ्ख्यस्तु केवलं किं कृतवान्, पुरुषमेधः इत्यस्ति, पुरुषमेधस्तु मेधः इति वर्तते इति कृत्वा पुरुषहिंसा इति प्रतीयते, परन्तु तथा नास्ति। पुरुषस्य वधः नैव निर्दिष्टः इति वक्तुं शक्नुमः। अपि च ते सर्वेपि युगान्तरधर्माः इत्यपि भवन्ति। कलियुगे तत्र प्रतिषेधः अनेकेषां वर्तते, तदपि अस्ति एकं। सर्वथापि तत्र अनेकाः हिंसाः प्रविष्टाः वर्तन्ते इति तु सत्यं। ताः हिंसाः साङ्ख्य एव तत्र किञ्चिदिव वैमत्यं प्रदर्शितवान्। तया हिंसया किञ्चिदिव पापं भवति, परन्तु तत् पापम् अत्यन्तं पुण्यापेक्षया अत्यन्तं न्यूनम् इत्युक्तवान् साङ्ख्यः। तत्र यथा क्षीरपानेन पुष्टिरपि भवति, कफदुष्टिरपि भवति। कफदुष्ट्यर्थं यत् कर्तव्यं तत् कृत्वा पुष्टिं सम्पादयन्ति क्षीरपायिनः इति इव तत्र किं भवति, अवश्यकर्तव्यत्वेन क्रियमाणया हिंसया, पशुहिंसया, अजादिहिंसया किञ्चित् पापं भवति। तस्य पापस्य प्रायश्चित्तं कर्तव्यं। यदि प्रायश्चित्तं न क्रियते तर्हि तत्र किञ्चित् लोकान्तरं गत्वा प्रत्यागमनकाले कश्चित् खेदः तेन भोक्तव्यो भवति इत्यादिकं साङ्ख्येन उक्तम्। अस्य खण्डनं ब्रह्मसूत्रेषु वर्तते। साङ्ख्यमतं साक्षात् खण्डितम् इत्येव न, तत्र पापलेशोपि न भवति इत्यपि ब्रह्मसूत्रकारः समर्थयति। तत् तथैव शङ्कराचार्यः भाष्यं तथैव रचयति। न केवलं शङ्करभगवत्पादः तत् आनुकूल्यं प्रदर्शयति, पश्चात् ये भक्तिमार्गे आगताः रामानुजमाध्वप्रभृतयः तेपि इममेव पक्षम् अनुसरन्ति इति दृश्यते। तस्मात् भक्तिमार्गानुयायिनामपि तत्र अस्मिन् विषये मतवैलक्षण्यं नागतम् इति तु सर्वैः अवगन्तव्यं। तथा सति तत्र प्राणिहिंसां विना यागः पूर्णो न भवति वा, उपायान्तरं नास्ति वा इति प्रश्नः क्रियते। प्राणिहिंसां विनापि अनेके यागाः वर्तन्ते। अग्निहोत्रे प्राणिहिंसा नास्ति, दृशपूर्णमासयोः प्राणिहिंसा नास्ति। कस्यामपि इष्टौ
प्राणिहिंसा नास्ति अनेके वर्तन्ते यागाः केचन यागाः प्राणिहिंसा सहितापि भवन्ति इत्येव तत्र प्राणिहिंसा तत्र स्वस्य कृते स्वर्गं प्राप्तुम् अन्यस्य प्राणिनः हिंसा कर्तुं शक्यते वा इति केचन चोदयन्ति तत्र किं उच्यते स्वस्य कृते स्वर्गं प्राप्तुं यानि काम्यकर्माणि विहितानि तत्रैव इमे अङ्गभूतपशुयागाः भवन्ति इति न नित्यत्वेन अवश्यकर्तव्यत्वेन विहिते ज्योतिष्टोमे अपि इयं प्राणिहिंसा अस्ति तर्हि किं करिष्यामः यतः स्वर्गार्थं चेत् मास्तु स्वर्गः त्यजामः प्राणिनः हिंसां कृत्वा स्वर्गो मास्तु इति परन्तु अवश्यकर्तव्यत्वेन विहितेषु कर्मस्वपि कुत्रचित् अङ्गभूता हिंसा दृश्यते इति विहिता दृश्यते इति तस्मात् तथापि कल्पयितुं न शक्यते अवश्यकर्तव्यत्वं तस्य प्राप्नोति इति स्थितिरस्ति इति प्रथमतः अवगन्तव्यं केचन किं चिन्तितवन्तः इत्युक्ते तत्र अश्वालम्भः इति वर्तते आलभतेः धातोः स्पर्श एव अर्थः तस्मात् तत्र हिंसा इत्येतत् सर्वं पश्चात् काले आगतम् अस्ति तत्र कालान्तरे तत् परिकल्पितम् इति वर्तते केचन कल्पनं वर्तते तदपि तथा स्वीकर्तुं न शक्नुमः यदि तथा परिकल्पनं कृतं पश्चात् इंटर्पोल्यूशन कृतं प्रक्षेपकृतः इत्यादिकम् उच्यते चेत् तद् स्वकीयं कल्पनमित्येव भवितुमर्हति यतोहि तत्र कदा आरब्धं कदा कल्पनं कृतं किमर्थं कल्पनं कृतम् इत्यादिकं वयं वक्तुं न शक्नुमः यतोहि सर्वेपि प्राणिनां हिंसां कर्तुं बिभ्यत्येव एवं तर्हि किमर्थम् अकस्मात् प्राणिनां हिंसा तत्र मध्ये योजिता स्यात् अपि च बहूनां वाक्यानां तदानीम् अप्रामाण्यं कल्पनीयं भवति केवलम् आलभति धातोः स्पर्शार्थकत्वम् अस्ति अस्तु नाम परन्तु अन्ये अनेके व्यापारः तत्र उक्ताः विशसनादि व्यापारः उक्ताः हृदयादीनां हविष्टमुक्तं तत्सर्वं कथं कर्तुं शक्नुमः एवञ्च बहूनां वाक्यानाम् अप्रामाण्यं सम्पादनीयं भवति तदपेक्षया तादृशकल्पनम् अकृत्वा यथावत् तत् स्वीकार एव उचितः अस्माकं कः क्लेशः प्राणिनां हिंसायां कश्चन क्लेशो भवतु नाम तदपेक्षया क्लेशो भवति वाक्यानाम् अर्थपरिवर्तने इति तदपेक्षया श्रमः एवं वर्तते वैदिकानां सम्प्रदाये तथा अस्ति वाक्यं यदि विद्यते तर्हि क्रियते नो चेत् न क्रियते इत्येव स्वकीयरागेण रागद्वेषादिना क्रियते इति तु नास्ति तत्र चार्वाकः पृच्छति खलु यदि हतः स्वर्गं गच्छति हतः प्राणी तर्हि स्वपिता किमर्थं न हन्यते स्वपिता किमर्थं न हन्यते स्वपिता किमर्थं न हन्यते यज्ञे इति पृष्टे किम् उत्तरं विधिर्नास्ति इत्येव स्वपिता हन्तव्यः इति तु विधिर्नास्ति अस्तु तर्हि यदि विधिः स्यात् तर्हि कुर्याद् वा तदुपरि सः पृच्छेत् न भवति विधिः यदि अस्ति तदानीमपि तत् करणं न भवति यतोहि विधिरस्ति इत्येतावन्मात्रेण न क्रियते तत्र बलवद्बाधकं यदि भवति तत्र ब्राह्मणहिंसायाम् अथवा पितृहिंसायां कियत् पातकम् उक्तमस्ति महत्पातकम् उक्तमस्ति तस्मात् तदुल्लङ्घ्य पितुः वधः कर्तव्यः इति तु न आयाति तस्मात् तादृशं वाक्यं वर्तते चेदपि सः अर्थवाद इत्येव गणनीयं भवति इति तत्र चार्वाकस्य सविधे वक्तव्यम् एतावतापि काचन उपपत्तिरस्ति वा इत्युक्ते उपपत्तिः एतावती एव चिन्तयितुं शक्यते तस्य वध्यमानस्य हन्यमानस्य जन्तोः हितं तत् भवितुमर्हति इति वयं वाक्यानुसारेण कल्पयितुं शक्नुमः यज्ञे हन्यमानस्य जन्तोः जन्मान्तरे महत्पुण्याय कल्पते तस्य उत्कृष्टलोकप्राप्तिर्भवति इति वेदेन उच्यते इदानीं वयं प्रष्टुं शक्नुमः तस्य जन्तोः उत्कृष्टलोकं प्रापयितुं तव कः अधिकारः अस्ति मम अधिकारः वर्तते सः जन्तुः उक्तवान् वा मम उत्कृष्टलोको भवतु मम यज्ञे वधो भवतु सर्वस्यापि प्राणिनः शरीरं स्वकीयं शरीरं वेदे वर्तते तत् तादृशं वाक्यमस्ति वाक्यमनन्तरं दृष्ट्वा वदामि पुराणेषु अवश्यं तत् कल्पनमस्ति तत् कल्पनं प्रामाणिकैः स्वीक्रियते च भाष्यकारादिभिरपि तत् अङ्गीकृतं तथैव स्वीकर्तुं शक्यते इति अस्ति तस्मात् तादृशं प्राणिन हन्यमानस्य हन्यमानेन प्राणिना उक्तं न वा इति नापेक्ष्यते हन्यमानः प्राणी कथयितुं न प्रभवति स्वकीयं हितं ज्ञातुं न प्रभवति स तु कथयति न वा इत्यनालोच्यापि
तस्य हितं प्रापयितुं मनुष्यस्य विवेकिनः अधिकारो वर्तते। अपि च मनुष्यः कथं करोति इत्युक्ते याज्ञिकः स्वस्य इदम् अवश्यविहितं कर्म इति रीत्या करोति। तत्र अवर्जनीयतया वेदेन विहितः यः प्राणिवधः सः प्राणिनः यदि जन्मान्तरे हिताय कल्पते तर्हि त्वया किमर्थं भेतव्यम् इत्येतावन्मात्रं तत्र चिन्त्यते। इदानीं किं भवति पश्यन्तु, प्राणिना उक्तं न वा, प्राणी तदपेक्षते न वा इत्युक्ते तेन वक्तव्यमिति नास्ति, अस्माभिः अपि तस्य हितं कल्पयितुं शक्यते। एतावद् उक्तेपि चार्वाकस्य सन्तोषो न भवति। चार्वाकस्य इत्येव न, चार्वाकस्य हृदयम् अस्माकमपि भवति, अस्माकमपि तत्र सन्तोषो न भवति। यतः एतावतापि हितं हितं नाम कियत्पर्यन्तं शरीरप्राणानपि नष्टान् कृत्वा किञ्चित् जन्मान्तरे हितं भवति, एतत् सर्वं प्रौढिवादः इति तु कथयेत्। एवं भवति वा कस्य विश्वासः इत्येवं कथयेत्। अस्तु, अस्माकं विश्वासो नास्ति, जन्मान्तरं भवति इत्यत्र विश्वासो नास्ति। एवं लोकान्तरप्राप्तिर्भवति इत्यत्र विश्वासो नास्ति, पुण्यलोकाः सन्ति इत्यत्र विश्वासो नास्ति, अस्माकं कुत्रापि विश्वासो नास्ति। अस्तु नाम वेदस्य उपरि क्रोधः कर्तुं न शक्यते इत्येतावन्मात्रम् अहं वदन्नस्मि। यतोहि वेदस्य तत्र विश्वासो वर्तते। वेदस्तु तादृशम् अभिप्रायेण तत्र प्राणिनः वधं विधत्ते। यद्यपि तत्र प्राणिनः वधस्य प्रयोजनं तत् साक्षात् प्रयोजनं कर्मणि प्रयोजनं तत् इति वेदो न वदति। वेदस्तु कर्मसाद्गुण्याय इत्येव वदति। तत् कथं कर्मसाद्गुण्याय कस्यचित् प्राणिनः वधः कर्तव्यः इति कथम् इति वयं प्रष्टुं न शक्नुमः। तादृशं वाक्यं दृश्यते, विद्यमानस्य तु वाक्यस्य अर्थं वक्तुं प्रभवामः तावदेव। तत्र अस्माकं कारुण्यं वा किमुच्यते, आधुनिकभाषया उच्यते चेत् सेण्टिमेण्ट्स् वा तत्र योज्यते चेत् वाक्यस्य अर्थो निर्णेतुं न शक्यते इत्येव। वस्तुगत्या अहम् इदं चिन्तयितुम् इच्छामि, प्राचीनाः अस्मिन् विषये कुतः कालुष्यं न प्राप्तवन्तः स्युः। इदानीम् अस्माकम् इदानीन्तनानां खलु महत् कालुष्यमस्ति। अहो अत्र प्राणिहिंसा प्रविष्टा वर्तते, एतत्तु अस्माकं महद् अपमानकरं जातं। वेदोपि एवं विधः करोति, एवं कर्तुं चोदयति अस्मान्, महदिदम् अपमानकरं जातम् इत्यस्माकं महती वेदना, मनोवेदना जायते। सत्यं जायते इति अहम् अङ्गीकरोमि। तत्र प्राचीनाः एते सर्वे अस्मिन् विषये स्वल्पामपि चिन्तां न प्रदर्शितवन्तश्चेत् महान्तः करुणामयाः अपि अस्माकं प्रातस्मरणीयाः केऽपि आचार्याः अस्मिन् विषये क्लेशं नानुभूतवन्तः। प्राणिहिंसा विषये तत्र किञ्चित् अन्यथा वाक्यार्थपरिवर्तनीयो वा न वा इति चिन्तां न कृतवन्तः इत्यस्य कारणं किम् इति किञ्चित् पर्यालोचयामः। तत्र अन्ततो गत्वा इदमेकम् उत्तरं मनसि धारणीयं भवति। शरीरं विनष्टं कृत्वापि जन्मान्तरे तस्य हितं प्रापयितुं किञ्चित् वधपर्यन्तं कृत्वापि तस्य जन्मान्तरे हितं प्रापयितुं यदि किञ्चित् कर्म वर्तते, तत् कर्म कर्तुं स्वल्पापि मनोवेदना न जाता इत्यस्य कारणं किम् इत्युक्ते अस्माकं तु तत्र महती मनोवेदना जायते इत्यस्यापि कारणं किम्, तदुभयं चिन्तयामः। तत्र चार्वाकस्य तु अवश्यं क्लेशो भवति, चार्वाकहृदयानाम् अस्माकमपि क्लेशो भवति। यतोहि वयं तु शरीरपात एव सर्वापेक्षया महान् अनर्थः इति चिन्तयामः। अस्माकम् आर्षपरम्परानुसारेण शरीरपातः प्राणविच्छेदः इति तु महान् अनर्थः इति नैव गण्यते। इदम् अंडर्लैन् कृत्वा स्थापनीयम्। इमम् अभिप्रायं मत्वा यदि भवन्तः पर्यालोचयन्ति तदा वेदस्य करुणा अस्ति न वा इत्यादि विषये किञ्चिदिव बुद्धिर्गच्छति। यतोहि महान् अनर्थकः अस्मिन् संसारे सर्वापेक्षया महान् अनर्थकः इति पृष्टे शरीरनाशः इति तु उत्तरम् आस्तिकदर्शनेषु क्वापि युष्माकं न लब्धुं शक्यते। शरीरपातः इत्युक्ते महान् अनर्थो नास्ति सः, तथा लोकान्तरप्राप्तिर्धीरस्तत्र न मुह्यति इत्युक्तरीत्या अत्यन्तं लाघवेन दृष्टः अयं विषयः। शरीरपातो नाम आस्तिकैः अत्यन्तं लाघवेन दृष्टो विषयः। तस्मात् प्राणविच्छेद एव महान् अनर्थः इति तु नास्ति। किन्तु नीचयोनिप्राप्तिः यत्र पुरुषार्थसम्बन्धो नास्ति तादृशस्य शरीरस्य प्राप्तिः तदेव महान् अनर्थः इति मन्यते।
नीचेषु लोकेषु प्राप्तिः, नीचेषु कुलेषु प्राप्तिः, नीचेषु शरीरेषु। नीचत्वं नाम किं? तस्य नीचत्वं नाम पुरुषार्थप्राप्तियोग्यत्वाभावः। इदमेव नीचत्वं। तिरश्चां जन्म नीचं जन्म इति कथनस्य कः आशयः इत्युक्ते ते सर्वे निन्द्याः इति आशयः आधुनिक लौकिकभाषया न गणनीयं, किन्तु अयम् आशयः तत्र मनुष्यस्य यादृशपुरुषार्थसम्बन्धः, भोगस्य वा मोक्षस्य वा यादृशः अधिकारः मनुष्यस्य वर्तते, तादृश अधिकारराहित्यमेव तत्र नीचत्वं नाम। पशुपक्षिणां जन्म यद्भवति तत्र नीचत्वं नाम। यद्ययं यज्ञे न हन्यते तर्हि कश्चित् अन्यः भक्षणार्थं हन्यते एव, तदानीं किं भवति? तेन किं कश्चन विशेषो भवति वा? अवश्यं भक्षणार्थं हन्यते। तेषां जन्म इत्युक्ते तादृशमेव वर्तते इति तु सर्वेणापि अकामेनापि अङ्गीकर्तव्यं। तर्हि तत्र किं भवति? शरीरविच्छेदो नाम महान् अनर्थः इति आर्षपरम्परायां नैव गण्यते इत्ययं कश्चन सूक्ष्मतमो विषयः। किमर्थमयं सूक्ष्मतमो विषयः इत्युक्ते एतत् श्रुत्वापि अस्माकं कुतः तत्र यज्ञहिंसायां मनोवेदना नैव शाम्यति इत्युक्ते वयम् अन्ततो गत्वा चार्वाकहृदया एव। अस्माकं तु शरीराभिमानः नैव त्यक्तुं शक्यते। अस्माकं यादृशः शरीराभिमानः तादृशशरीराभिमानः अन्येषामपि भवति इति तु वयं चिन्तयामः एव। तत् विच्छेदे सति इतः परं चार्वाकस्य दृष्टिस्तथैव। अतः शरीरातिरिक्तम् आत्मानं सः न मन्यते। शरीरातिरिक्तम् आत्मानं यो न मन्यते तस्य तु शरीरस्थितिपर्यन्त एव पुरुषार्थः, ततः परं न कोऽपि पुरुषार्थः इति कृत्वा शरीरनाशं महान्तम् अनर्थं मेनिरे चार्वाकाः। तस्मात् ते पृच्छन्ति प्राणिहिंसां कृत्वा त्वया किं क्रियते इति। इत्थं वदन् सः अन्येषां प्राणिनां भक्षणमपि कदाचित् अनुमन्येत, न जानीमः। वयं तु चार्वाकाः कीदृशाः इत्युक्ते यज्ञहिंसां श्रुत्वा कोपं कुर्मः, भक्षणे तु लज्जां न प्रकटयामः इति बहूनां विषये मया उच्यते। तस्मात् तत्र अर्धचरतीयं तु न कर्तव्यं। यज्ञे तु विहिता वर्तते, परन्तु इदं तु एकं माध्यस्थ्यम् ऊढ्वा वक्तुमिच्छामि। हिंसामयान् यज्ञान् परित्यज्य अन्येपि मार्गाः उक्ताः, तत् स्थाने प्रतिनिधिभूतान्यपि कर्माणि विहितानि भवन्ति इति कृत्वा येषां तत्र दृढप्रत्ययो नास्ति, दृढो विश्वासः येषां नास्ति, तैः यथासम्भवं हिंसामयानां कर्मणां वारणम् उचितम् इति तु वयं चिन्तयितुं शक्नुमः। यतोहि अस्माकं तु अन्ततो गत्वा ईषदिव चार्वाकवासना वर्तते एव। शरीरनाशादुपरि शरीरनाशमपि सोढ्वा किञ्चित् हितं भवति इत्येतत् कल्पनम् अस्माकं बुद्धिगोचरं न भवति इति किं कुर्मः? अस्माकं स्थितिस्तादृशी वर्तते। तस्मात् तादृश्यां स्थितैः अस्माभिः किं भवति? मैत्रो ब्राह्मण उच्यते इति भवति। तत्र जपेनैव सर्वं साधयन् मैत्रो ब्राह्मण उच्यते इति मनुस्मृतौ आगच्छति। तादृशः मैत्रो ब्राह्मणः मैत्र्या सर्वं कुर्वन् अपि कश्चन जीवनक्रमः निर्दिष्टो वर्तते खलु। तस्मात् एते सर्वेपि जीवनक्रमाः निर्दिष्टाः। अकस्मात् वयं तत्र कारुण्यं नास्ति वेदस्य इति तु कल्पयितुं न शक्नुमः इत्यत्रैव मम आग्रहः। यतोहि कारुण्यं नाम किमिति वक्तव्यं, हिंसा नाम का इति वक्तव्यं। हिंसा कर्तुं शक्यते वा इति। हिंसा कर्तुं शक्यते वा इत्युक्ते रागद्वेषादिमूला हिंसा सर्वथा प्रतिषिद्धा वर्तते, तत्र सन्देहस्पन्दोऽपि नास्ति। मा हिंस्यात् सर्वा भूतानि इत्यादि प्रतिषेधवशात् हिंसा वारणीया इत्यत्र सन्देहो नास्ति। विहिता हिंसा इति काचन हिंसा वर्तते, तस्याः हिंसायाः विषये मया एतावत्पर्यन्तं भाष्यमाणम् आसीत्। विहितायाः हिंसायाः विषये करुणामयाः अपि महान्तः आचार्याः किमर्थम् अन्याभिप्रायं न प्रकटितवन्तः इत्युक्ते तेषाम् अभिप्रायः ईदृशो वर्तते इति वदन्नस्मि। शरीरनाशं कृत्वापि यदि कस्यचित् प्राणिनः यदि महद्भितं भवति तर्हि अस्तु नाम किमर्थं तद्वारणीयं? यज्ञे हतस्य महत् पुण्यं भवति, ऊर्ध्वलोकप्राप्तिर्भवति चेत् भवतु नाम, वयं के वारयितुं वरागाः इति ते चिन्तितवन्तः स्युः इति न। अनेनैव मार्गेण एतानि दर्शनानि सर्वाण्यपि प्रवृत्तानि भवन्ति। तस्मात् यज्ञहिंसायाः विषये निषेधः तत्र दर्शनेषु नैव उपलभ्यते इति उपपादयितुं शक्नुमः। अस्माभिः किं कर्तव्यमिति विषयः अन्यः।
एवम् एवम् अस्मिन् विषये एतावति मया उक्तेपि तत्र मनप्रत्ययो न भवति इति तु सत्यं। तत्र कारणम् इदमेव, यतः अस्माकं तु शरीरनाशं सोढुं न शक्नुमः यथा वयं शरीराभिमानिनः तथैव इति कृत्वा तथा स्यात्, तदस्तु नाम। परन्तु वेदस्य पद्धतिः इयं भवति इति, तत्र बुद्धेन आगत्य करुणा पाठिता इति एतत् सर्वम् अन्याय्यं। तादृशमार्गे वयम् इदानीं तत् उपपादयितुं नेच्छामः इति तावन्मात्रम् उच्यते। इदानीं तु बुद्धानां सम्प्रदायोपि अस्माभिरेव बोधनीयः इति स्थितिरस्ति। यतः बुद्धपण्डिताः न सन्ति, ते यत्किमपि कुर्वन्तः सन्ति। बौद्धग्रन्थाः अपि तार्किकपद्धत्या रचिताः वर्तन्ते, तेषामपि व्याख्यानं कर्तव्यं चेत् अत्रत्यैः साम्प्रदायिकपण्डितैरेव कर्तव्यम् इति स्थितिरस्ति। तस्मात् इदानीं तु तत्र बुद्धसम्प्रदायं बहु जानन्ति इति ये केचन दृश्यन्ते, तैरपि ग्रन्थव्याख्याने महान् श्रमो अनुभूयते। यतः ते इन्फर्मेशन् दास्यन्ति, न तु ग्रन्थव्याख्यानं कर्तुं प्रभवन्ति। यतोहि ग्रन्थास्तु तर्कजटिलाः, अस्माकं तर्कशास्त्रप्रक्रियाम् अनुसृत्य कृताः प्रायेण ग्रन्थाः, संस्कृतग्रन्थाः इति कृत्वा तत्र व्याख्याने व्याख्यानकरणाय अस्मदीयपद्धत्यनुसारं ये शास्त्राध्ययनं कृतवन्तः ते एव प्रभवन्ति इति कृत्वा अन्ततो गत्वा बुद्धमतमपि अस्माकं सकाशे एव वर्तते इति वयं स्वाभिमानं वक्तुं शक्नुमः। अस्तु नाम, एवं रीत्या किञ्चित् हिंसाविषये विचारं कृतवान्। अनन्तरं किमस्ति, अन्यदपि अनेके अंशाः, अन्येपि अनेके अंशाः वक्तव्याः इति चिन्तितम्। इदानीं बुद्धविचारं कृत्वा अग्रे बहु दूरं गतम्। अस्तु नाम, अनन्तरम् आचारप्रामाण्यं, शिष्टाचारप्रमाणम् इति विषये कथं निरूपणं कृतं वर्तते। शिष्टाचारः प्रमाणम् इत्युक्ते कोऽभिप्रायः, शिष्टैः यत्किमपि क्रियते तत्सर्वं धर्मे प्रमाणं भवति इत्यभिप्रायो वा इत्यादिकं विचार्य तथा नास्ति इति निरूपितं। शिष्टैः धर्मबुद्ध्या यत् क्रियते तत्र अविच्छिन्नशिष्टाचारपरम्परा यत्र वर्तते तस्मिन् अंशे एव शिष्टाचारविधया प्रामाण्यं निरूपयितुं शक्यते। स्मृतिविरोधो वा श्रुतिविरोधो वा भवति तर्हि शिष्टाचारमात्रेण प्रामाण्यं निरूपयितुं न शक्यते इत्युक्तं। तत्रापि सर्वत्रापि अनेके अंशाः भवन्ति। आर्यं म्लेच्छाधिकरणम् इत्यस्ति। अदृष्टफलं वर्तते इत्यत्र किं प्रमाणम् इति पृच्छति। यतः अदृष्टफलं तु अवश्यं कल्पनीयं, सर्वत्र इति न। यत्र तु दृष्टं फलं न सम्भवति तत्र अदृष्टं फलं कल्पनीयं। दृष्टे सम्भवति अदृष्टफलकल्पना मास्तु, परन्तु दृष्टं फलं यत्र न सम्भवति, अविच्छिन्न अनुष्ठानपरम्परा वर्तते, तत्र तु श्रुतिस्मृत्यादिविरोधो नास्ति, लोभादिमूलकत्वं न प्रतीयते। एवं सर्वं परीक्ष्य बहुविधा परीक्षा तत्र उक्ता अस्ति। बहुविधा परीक्षा उक्ता। वैसर्जनहोमीयं वासः अध्वर्युपरिगृह्णाति इत्येका स्मृतिः। इयं स्मृतिः कदाचित् धर्ममूलिका वेदमूलिका न भवति इति भाष्यकारैः उक्तं। कदाचित् अध्वर्योः तत्र वस्त्रे लोभः स्यात्, लोभमूलिका अपि सम्भाव्यते इति भाष्यकारैः उक्तम्। एवञ्च सर्वं विचार्यैव तत्र प्रामाण्यं कल्पयितुं शक्यते इत्यस्ति। तदर्थं बहूनि उदाहरणानि परीक्षितानि। बहूनां शिष्टाचाराणां विषये परीक्षा तत्र कृता विद्यते। इत्युक्ते अहं किमर्थम् इदम् इण्डेक्स् कथयन्नस्मि इत्युक्ते ये तत्र तद्विषये विचारं ज्ञातुम् इच्छन्ति तैः अयं ग्रन्थभागो द्रष्टव्यः इति। अनन्तरं शब्दव्यवहारविषये अनेके अंशाः, तत्रैव व्याकरणाधिकरणम् इत्यादिकम् आगच्छति। शब्दस्य अर्थविचारे एक एव शब्दः शिष्टैः इत्युक्ते आर्यैः, आर्याः इत्युक्ते केचन समुदायविशेषाः इति न चिन्तयन्तु। ये वेदमार्गम् अनुसृत्य प्रवर्तन्ते ते आर्याः। तत्र आर्यैः कश्चित् शब्दः कस्मिंश्चित् अर्थविशेषे प्रयुज्यते। म्लेच्छैः, म्लेच्छाः नाम तत्र किं भवति, संस्कृतैः शब्दैः व्यवहारं कर्तुं न प्रभवन्ति ते म्लेच्छाः। तैः स एव शब्दः अन्यस्मिन् अर्थे प्रयुज्यते। तर्हि कस्मिन् अर्थे शब्दस्य शक्तिः कल्पनीया इति कश्चन विचारः। तर्हि आर्यैः यस्मिन् अर्थे शक्तिः कल्प्यते तस्मिन् अर्थे शब्दस्य शक्तिः कल्पनीया। एवमेव शब्दस्वरूपं कथं भवति इत्युक्ते यत्र व्याकरणसम्मतिरस्ति तत्रैव शब्दस्वरूपं तिष्ठति। यत्र व्याकरणं साक्षात् न प्रवर्तते तत्रापि उच्चारणमात्रेण शब्दस्वरूपप्रामाण्यं गृह्यते।
तत्रापि म्लेच्छाः यदि अन्यादृशम् उच्चारणं कुर्वन्ति तस्य प्रामाण्यं नास्ति इत्यादिकम् उक्तं। तत्र किं कारणत्वेन प्रदर्शितम् इत्युक्ते इदम् एकम् अवधेयं भवति। तत्र भाषा इति या वर्तते सा म्लेच्छो नाम एष यद अयम् अपशब्दः इति अस्ति। म्लेच्छो नाम एष यद अपशब्दः तदेव मया उक्तं। म्लेच्छः इति अव्यक्तायां वाचि इति, अपशब्दविषये म्लेच्छशब्दः अस्ति। अपशब्दैः व्यवहारं कुर्वन्ति ते म्लेच्छाः इति पुरुषविशेषपरतयापि शब्दप्रयोगः अस्ति। तत्र भाषा इति या वर्तते अस्माकं सा केवलं व्यवहारमात्रसाधनम् इति मन्यन्ते म्लेच्छाः। व्यवहारो नाम परस्परं कम्युनिकेशन्, तत्र व्यवहारमात्रसाधनं मन्यन्ते भाषां। शिष्टास्तु तथा न। शिष्टानां दृष्ट्या भाषा केवलं व्यवहारमात्रसाधनं न, किन्तु अदृष्टसाधनमपि भवति इति। तस्मात् भाषायाः नियतं स्वरूपं रक्षणीयम् इति केषां तत्र श्रद्धा भवति इत्युक्ते म्लेच्छानां तत्र श्रद्धा न भवति। नियत अर्थसम्बन्धः नियत शब्दस्वरूपं च रक्षणीयम् इति येषां ये तत्र बद्धादराः भवन्ति तेषां व्यवहारे एव तत्र प्रमाणत्वेन आदर्तव्यः, न तु म्लेच्छानां व्यवहारः। तस्मात् यस्मिन् अर्थे आर्याणां म्लेच्छानां च विवादः तस्मिन् विषये आर्याणां या प्रसिद्धिः सा एव परिगणनीया इति अनया युक्त्या निर्णयः कृतः। यद्यपि म्लेच्छानां व्यवहारोऽपि अर्थबोधाय कल्पते, परन्तु आर्यास्तु भाषा केवलम् अर्थबोधनाय किमपि साधनम् इत्येतावन्मात्रं न मन्यन्ते इत्ययं विशेषो वर्तते। भाषा इत्येतत् अस्माकं प्रमाणम् इति प्रमाणपदवी तत्र वर्तते। अत एव नियतं स्वरूपं भाषायाः नियतार्थसम्बन्ध व्यवस्था च परिपालिता इति कृत्वैव इदानीमपि अनादिकालप्रवृत्तानां वेदवाक्यानां वयम् अर्थं परिकल्पयितुं प्रभवामः। यदि इदं न परिपालितं स्यात् तथा आङ्ग्लभाषायां शतकद्वयात् पूर्वं यत् विलिखितं तदिदानीम् अर्थबोधं न जनयति इति स्थितिः अस्माकं भवति स्म। तथा नास्ति। इदानीमपि वयम् अर्थबोधं प्राप्नुमः इत्यस्य कारणं किम् इत्युक्ते भाषायाः नियतं स्वरूपं रक्षितम् इत्येतदेव कारणम्। ईदृशं कारणं तत्र न्यायनिर्णयाय स्वीकृतमस्ति। एते अंशाः तत्र चिन्तिताः वर्तन्ते मीमांसा अधिकरणेषु। यत्र तु आर्याः कस्मिन्नपि अर्थे शब्दं न वदन्ति तत्र अर्थविशेषो न ज्ञायते, तस्यां दशायां म्लेच्छैः यस्मिन् अर्थे शब्दप्रयोगः क्रियते सः अर्थः शब्दार्थत्वेन परिकल्पयितुं शक्यते इत्यपि निर्णीतं पिकनेमाधिकरणे। पिकनेमाधिकरणम् इत्येकम् अधिकरणम्। एवम् उच्यते चेत् बहु वक्तुं शक्यते। एवमेव अधिकरणानां तात्पर्यम् उक्त्वा गच्छामश्चेत् कुत्रापि परिसमाप्तिर्न भवति। तस्मात् किमपि संक्षेपेण वक्तव्यमित्येव मम आशयः। श्वः अपि किञ्चित् उक्त्वा अवशिष्टं ग्रन्थभागं व्याख्याय श्वः अहम् इदं व्याख्यानम् उपसंहरामि। अदृष्टफलस्य युक्तिमत्वम्। अदृष्टं कल्पनीयमिति कुत्र अस्ति इति पृच्छति। अदृष्टं कल्पनीयमित्यस्मिन् विषये द्वितीयाध्याये चोदना पुनरारम्भः इत्येकम् अधिकरणमस्ति। तत्र अदृष्टकल्पनाविषये अस्ति। द्वितीयाध्याये प्रथमे पादे द्वितीयम् अधिकरणम्। द्वितीयाध्याये प्रथमाधिकरणं भावार्थाधिकरणमिति, तदनन्तरम् अधिकरणम् अदृष्टकल्पनाविषये अस्ति। एतावता अद्य उपसंहरामि। नमस्कारः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्ण